पर्याये शैक्षिक संवत्सरस्य प्रथमम् अधिवेशनम् इदं विद्यते। तदर्थम् अस्माकं भाग्यवशात् विश्वनाथ गोपालकृष्ण शास्त्रीवर्याः आगताः। तेषां कृते पुनः पुनः अस्माकं महाविद्यालये पक्षतः यथा वा सञ्चालकेन वासुदेव महोदयेन उक्तं तद्वत् पुनः पुनः तत्र धन्यत्वनिवेदनपूर्वकं स्वागतवचांसि निवेदयामि। छात्राणां कृते किञ्चित् वक्तव्यम् इति तान् अधिकृत्य किञ्चिदिव अहं वदामि। विश्वनाथ गोपालकृष्ण शास्त्रीवर्याः इदानीन्तन पंडितेषु अग्रगण्याः विराजन्ते। ते च इदानीम् आन्ध्रदेशे निवसन्ति। तत्र अस्माकं महाविद्यालये बहुः कालात् प्राक् प्रिन्सिपाल् प्राचार्यः इत्युक्ते एव के बालसुब्रह्मण्यशास्त्रिणः इति ते आसन्। प्राचार्यः प्रिन्सिपाल् इत्युक्ते एव तच्च पदं योगरूढ्या तेषामेव बोधकम् आसीत्। किं कारणम् इत्युक्ते प्रायः तत्र 21 अथवा 23 वर्षेभ्यः अनुस्यूततया ते प्राचार्याः आसन् अस्य महाविद्यालयस्य। तद्वत् छात्राणां कृते विश्वनाथ गोपालकृष्ण शास्त्री वर्याः तत्र श्री गौतमी विद्यापीठम् ओरियेंटल कॉलेज इति तत्र यदि वयं पश्यामः प्रायः 26 वर्षाणि एते प्राचार्याः आसन्। बहुकालं प्राचार्यत्वम् इत्युक्ते वस्तुतः अहम् इदानीं 2 वर्षाभ्यां तत्र आभारी प्राचार्यरूपेण अहं कार्यं कुर्वन् अस्मि। कियान् श्रमः इति इदानीं मया अनुभूयते, परन्तु तत्र 26 वर्षपर्यन्तं तदपि पदं निरूढं किञ्च विद्वत् कार्यमपि सर्वं निर्वर्तितम् इत्युक्ते तत्र महान् परिश्रमः येभिः महद्भिः कृतं स्यात् इति अस्माभिः अनुमातुं शक्यते। तादृश किं महत्वविशिष्टाः एते अतिथिवर्याः। तत्र एतेषां शृङ्गगिरि श्रीचरणानां सन्निधौ एतेषां कुटुम्बस्य अत्यन्तं दृढा भक्तिः परम्परा भक्तिः विद्यते इति एतेषां बायोडाटा दर्शनेन अस्माभिः ज्ञायते। तत्र प्रथमे विद्वांसः नानाशास्त्र नदीष्णाः एते महान्तः, तथापि प्रथमे विद्वांसः वैयाकरणाः इति ध्वन्यालेखे उक्तवत् एतेषां प्रथम विद्याग्रहणं तावत् व्याकरणम् इति ज्ञायते। तत्र पेरी सूर्यनारायण शास्त्रिणः इति अत्यन्तं प्रसिद्धाः। तेषां तत्र बहूनां व्याकरणग्रन्थानां व्याख्यादिकं तैः रचितं। तेषां निकटे व्याकरणशास्त्रम् अधीतं। किञ्च इतरेषां वेदान्तविषये तद्वत् मीमांसायां तद्वत् न्याये इति न्यायविषये विशिष्य काञ्चीपुरे अस्माकं महान्तः आसन् सुब्रह्मण्यशास्त्रिणः, गोडा सुब्रह्मण्यशास्त्रिणः इति। तेषां निकटे सर्वं वेदान्तः तद्वत् न्यायशास्त्रम् इति तत्सर्वम् अधीतम् इति ज्ञायते। तत्र अस्माकं महाविद्यालयेन साकमपि एतेषां सम्बन्धः विद्यते। कः इत्युक्ते राणीशास्त्रिणः इति ते अस्माकं महाविद्यालयस्य भूतपूर्वछात्राः। तेषां निकटे अधीतम् अस्माकं महाविद्यालयस्य ये छात्राः तेषां सविधे अधीतम् इति तादृश सम्बन्धः अस्माकं महाविद्यालयस्य विद्यते। अतः एतेषाम् आगमनेन इदं दिनं यथा वा निर्दिष्टं शैक्षिकवत्सरस्य प्रथमम् अधिवेशनमिति इदं दिनं सुदिनं जातम् एतेषां दर्शनेन अपि। किञ्च छात्राणां कृते एतेषां वाक्यार्थविचारप्रस्तावः छात्रैः सम्यक् अस्माभिः सर्वैः अपि सम्यक् श्रोतव्यः। महद्भिः तत्र एतेषां ज्ञानवृद्धाः वयोवृद्धाः अपि एवञ्च सर्वासु अपि सभासु एतेषाम् आध्यक्ष्यं प्रथम आध्यक्ष्यं विद्यते। किञ्च शृङ्गेरी श्रीचरणाः यदा अत्र आगतवन्तः मद्रपुरीं तदानीं विशिष्टपुरस्कारेण पुरस्कृताः एते महान्तः। राष्ट्रपति पुरस्कारादि पुरस्कृताः एते महान्तः। इदानीं सर्वासु अपि सभासु एते एव अध्यक्षाः सन्ति। तथा ये वाक्यार्थप्रस्तावं कुर्वन्ति तत्सर्वं सावधानेन श्रुत्वा तस्य परिष्कारकरणे सावधानेन इत्युक्ते तत्र क्षमया साकं परिष्कारकरणे एते अत्यन्तं किं सरलाः कुशलिनः
तथा सन्ति। अतः एतेषां वाक्यार्थप्रस्तावः कथमस्ति इति सर्वैः अपि अस्माभिः छात्रादिभिः सर्वे सम्यक् श्रोतव्यं। विषयप्रस्तावः कथं क्रियते, तत्र विषयाः सर्वत्र प्रसृताः भवन्ति। अस्माकं यथा वा सुलभं स्यात् तथा विषयः सुलभः स्वीकृतः, वृद्धिरादैच् इति विषयः स्वीकृतः। इदं च सूत्रं सर्वत्र लघुकौमुद्यां विद्यते, कौमुद्यां विद्यते, महाभाष्ये विद्यते, काशिकायाम् इति सर्वत्र इदं सूत्रं विद्यते। अतः छात्राः तावत् सावधानेन अस्य श्रवणं कुर्युः इति छात्रान् प्रार्थये। यथा वा भाष्यकारः निर्दिशति, माङ्गलिकः आचार्यः वृद्धिशब्दम् आदौ प्रयुङ्क्ते इति वदति। सिद्धशब्दविषयेपि वदति, वृद्धिशब्दविषयेपि वदति। तद्वत् आचार्यैः वृद्धिरादैच् इति इदं सूत्रं गृहीतम्। एते आचार्याः अपि माङ्गलिकाः, यतः सः शब्दः गृहीतः अतः एते माङ्गलिकाः इति एतेषां दर्शनेन वयमपि माङ्गलिकाः सम्पन्नाः। अतः छात्राः सावधानेन अस्य वाक्यार्थप्रस्तावस्य श्रवणं कुर्युः। विषयाः तत्र तत्र यद्यपि साधारणं सूत्रम् इति ज्ञायते अस्माभिः, तथापि तद्विषये अगाधविचाराः सन्ति, तत्र तत्र प्रसृताः। तेषां क्रोडीकरणं यथा वा आचार्याः कुर्वन्ति, येन क्रमेण शब्दस्य विनियोगः वा भवतु, आनुपूर्वी भवतु, अर्थस्य आनुपूर्वी वा भवतु, कथं वा महद्भिः प्रस्तूयते इति सावधानेन श्रोतुं वयं सर्वेपि सिद्धाः स्मः इति पुनः पुनः भवताम् आगमनेन वयं धन्याः इति पुनः पुनः स्वागतं निवेद्य, अन्ये ये अस्माकम् आचार्याः प्राध्यापकाः सन्ति तेषां कृतेपि स्वागतं निवेद्य, केचन छात्राः वाक्यार्थ विचारं प्रस्तोतुं सिद्धाः सन्ति। तेषामपि वाक्यार्थ प्रस्तुतिं कृपया भवन्तः श्रुत्वा तानपि यथा सौकर्यं परिष्कुर्वन्तु इति प्रार्थये। अत्र विद्युत् विगता विद्यते, तथापि अन्येन केनापि माध्यमेन वयं सर्वेपि सङ्गताः। अतः पुनः पुनः सर्वेषां ये अन्येपि सामाजिकाः छात्रादयः सन्ति तेषां कृते, संयोजकानां कृते, प्रचालकानां कृतेपि धन्यवादान् स्वागतेन साकं धन्यवादान् अपि निवेद्य विरमामि। नमांसि। स्वकीय वाक्यार्थ प्रस्तावेन अस्मान् अनुगृह्णन्तु इति विश्वनाथ गोपालकृष्ण शास्त्री महोदयाः सादरं सम्प्रार्थ्यन्ते। श्री गुरुभ्यो नमः। सदाशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। विवेकिनं महाप्रज्ञं धैर्य औदार्य क्षमानिधिं सदा अभिनवपूर्वं तं विद्यातीर्थ गुरुं भजे। भारती करुणापात्रं भारतीपदभूषणं भारतीपदमारूढं भारतीतीर्थमाश्रये। विद्या विनयसम्पन्नं वेतरागं विवेकिनं वन्दे वेदान्ततत्त्वज्ञं विधुशेखर भारती। श्री गुरुचरणारविन्दाभ्यां नमो नमः। ओं नमः पाणिनि कात्यायन पतंजलिभ्यः शब्दविद्या संप्रदायकर्तृभ्यः वंशऋषिभ्यो नमो गुरुभ्यः। अत्र सभायाम् उपस्थितान् मणिशास्त्रिणः पंडितमणीन् एवं आचार्यपादान् प्राचार्यवर्यान् एवं वासुदेव प्रभृतीन् विदुषश्च प्रणम्य महान् अवकाशः कल्पितः। अहं तु तत्र आगन्तुं न पारयामि, अतः अयमपि अवकाशः माध्यमेनैव वक्तव्यः इति आदिष्टं। ततः प्रथमतः एव धन्यं मन्ये अहम् आत्मानं। भद्रपुरी मैलापूर संस्कृत कलाशाला इति तु अत्यन्तं प्रसिद्धा भवति। यथा प्राचार्याः इदानीमेव अवादिशुः, अहमपि प्रशिष्यः कलाशालायाः। अस्माकं गुरवः राणीशास्त्रिणः तत्रत्य भूतपूर्वछात्राः, तेषां शिष्यरूपेण अहमपि तत्र प्रशिष्यः भवामि। एवं यदा मम राष्ट्रपतिपुरस्कारः मया लब्धः तदानीं मम अभिनन्दनमपि तस्यामेव कलाशालायां कृतं। बहुवारं दृष्टमपि, कृष्णमूर्तिशास्त्रिणः मणिशास्त्रिणः इत्येवं सर्वेपि परिचिताः सन्ति। बहुवारम् आगतं भद्रपुरी कलाशालां प्रत्यपि। इदानीं अभिनवविद्यातीर्थमहास्वामिचरणानां नाम्ना स्वातिवाक्यार्थविद्वत्सभायां किञ्चित् वक्तव्यम् इति आदेशः लब्धश्चेत् तर्हि गुरूणां स्मरणं भवति। तत्र विद्यातीर्थमहास्वामिचरणानामेव समक्षम् अहं प्रथमतः न्यायशास्त्रे सत्प्रतिपक्षे वाक्यार्थम् अकरवम्। तदानीम् अभिनवविद्यातीर्थस्वामिचरणाः आसन्। एवं तत् शिष्याः जगद्गुरुभारतीतीर्थमहास्वामिनः अपि आसन्।
एवं तिरुमलक्षेत्रे यदा सपर्कर अद्वैत वेदान्तसभा आसीत् तदानीमपि मया अपूर्वः अवकाशः लब्धः। अवयवग्रन्थे मम वाक्यार्थः समापितः। तदानीं ज्येष्ठमहासन्निधानं श्रीचरणाः आगतवन्तः। तदानीं जगद्गुरुचरणाः माम् आदिष्टवन्तः, पुनः गुरवः आगताः, पुनः वाक्यार्थः पुनः उच्यताम् इति ते आदिष्टवन्तः। अतः तादृश महानुभावानां ज्येष्ठमहासन्निधानं श्रीचरणानाम् आशिषः मया लब्धाः इति अहं कृतार्थं मन्ये आत्मानम्। अस्यां सभायां वृद्धिराजैचितसूत्रम् अधिकृत्य किञ्चित् वक्तव्यम् इति निश्चितम्। प्रथमतः अस्मिन् वार्षिकसन्दर्भे अस्मिन् पर्याये प्रथमः वाक्यार्थः अयमिति कृत्वा वृद्धिराजैचितसूत्रं गृहीतम्। अध्येतारश्च वृद्धियुक्ता यथा स्युः इति भाष्यकाराणां पङ्क्तिः। अतश्च छात्राणामपि वृद्धिः भवेत्, अस्माकमपि वृद्धिः भवेत् इत्युक्त्या व्याकरणे वक्तव्यं चेत् तर्हि वृद्धिरादेशसूत्रं स्वीकृत्य वच्मि इति अवादिशम्। अतः वृद्धिरादेजित्यत्र यथा समयं यथा भानं किञ्चित् उच्यते। मम शब्दः श्रूयते खलु? सम्यक् सम्यक् श्रूयते। भवतां सर्वेषां दर्शनं नासीत्, अतः पृष्टं मया। अस्तु। इदानीं वृद्धिरादैच् इति अष्टाध्याय्यां प्रथमं सूत्रं भवति। एवं वृद्धिरादैच् इत्यत्र इमे विषयाः प्रस्तोतव्याः भवन्ति। छात्राणां सौकर्यार्थं के विषयाः इदानीं प्रस्तूयन्ते इति तु प्रथमतः नाम्ना पदार्थसङ्कीर्तनम् उद्देशः इति रीत्या किञ्चित् उद्देशरूपेण वच्मि। पदविभागः कथं कर्तव्यः, द्विपदं वा सूत्रं त्रिपदं वा सूत्रम् इति एको विचारः। एवं वृद्धिरादैच् इत्यत्र चोःकुः इति सूत्रेण कुत्वं कस्मान्न भवति इत्यपि प्रश्नः अस्ति। तस्मिन् विषये अपि वाक्यार्थः करणीयः भवति। तदनन्तरं तद्भावितानां ग्रहणं वा आदैच् मात्रस्य ग्रहणं वा इति विचारः अस्ति। वृद्धिशब्देन विहिताः ये आकार इकार उकाराः तेषामेव ग्रहणं वा अथवा आदैच् मात्रस्य ग्रहणं वा इत्यपि अयं विचारः अस्ति। एवं इदं सूत्रं संज्ञासूत्रमिति कथं निश्चीयते, अतः संज्ञाधिकारः कर्तव्यः, संज्ञासम्प्रत्ययार्थः इति एकः प्रश्नः कृतः, तस्य समाधानमपि अस्ति। तदनन्तरं अन्योन्याश्रयदोषः कश्चन अस्ति इति अन्योन्याश्रयदोषपरिहाराः अपि कर्तव्यः इति अपि अस्ति। इमे विषयाः साधारण्येन वर्तन्ते। तप्रकरणप्रयोजनं तु अन्ते वर्णितमस्ति। इदानीं प्रथमतः पदच्छेदविषये आरभामहे। इदं द्विपदं सूत्रम् इति एकं मतं, त्रिपदं सूत्रम् इति अन्यत् मतं। वृद्धिः आदैच् इति पदविभागः कृतः। तत्र युक्तिः का इत्युक्ते कृतमनयोः साधुत्वम् इति भाष्यकाराणां पङ्क्तिः अस्ति। अनयोः इत्यत्र अनयोः पदयोः इत्यर्थे स्वीकृते तर्हि पदद्वयमेव आगच्छति, वृद्धिः आदैच् इति। इदानीं कृतमनयोः साधुत्वम् इति भाष्यपङ्क्तिं स्वीकृत्य अनयोः पदयोः इत्युक्ते आदैच् इति एकं पदम् इति विभावयामः। आदैच् इति कथं पदं भवति चेत् द्वन्द्वः आश्रयणीयः। द्वन्द्वश्च द्विविधः वर्तते, इतरेतरयोगद्वन्द्वः समाहारद्वन्द्वश्च। उभयत्रापि क्लेशः अस्ति। आच्च ऐच्च इत्युक्ते द्विवचनं भवेत् इतरेतरयोगद्वन्द्वाश्रयेण। समाहारद्वन्द्वाश्रयेणे च द्वन्द्वात् चतुषहान्तात् समाहारे इति समाहारः समासान्तः टच् प्राप्नोति। उभयमपि न कृतम्। अतः तत्र का प्रक्रिया आश्रयणीया इति चेत् तत्र शास्त्रकारा ग्रन्थेषु आच्य ऐच्य आदैचौ इत्येव भवितव्यं, परन्तु सुपां सुलुक् इत्यादिना लुक् भवति इति एकं समाधानम् इतरेतरयोगद्वन्द्वाश्रयणे कृतम्। तर्हि समाहारद्वन्द्वः आश्रीयते चेत् तर्हि समासान्तः कुतो न भवति इत्युक्ते समासान्तविधिरनित्यः। प्रत्ययरमुष्वादयः इत्यादि सूत्रे राजनशब्दग्रहणमस्ति। तत्र राजनशब्दग्रहणं किमर्थं, राजाः सखिभ्यश्च इत्यनेनैव सिद्ध्यति। पुनः प्रत्ययरमुष्वादयः इत्यत्र अंशादिगणे राजनशब्दपाठः किमर्थः, अतः तेन ज्ञायते समासान्तविधिरनित्यः। एवं रीत्या वृद्धिः आदैच् इति पदद्वयम् इत्यस्य उपपादनं कृतम्। परन्तु भाष्ये पस्पशान्निके एव न केवलं चर्चापदानि व्याख्यानं वृद्धिः आत् ऐच् इति कण्ठरवेण
पदत्रयं तत्र श्रावितं भाष्यकारैरेव उक्तं न केवलं चर्चापदानि व्याख्यानं वृद्धिः आत् ऐच् इति किन्तु व्याख्यानं तत्र उदाहरणं प्रत्युदाहरणम् इत्येतत् समुदितं व्याख्यानं भवति इति तत्र प्रकरणे उक्तं तत्र कण्ठरवेण त्रिपदं सूत्रम् इत्युक्तं तर्हि पदत्रयं वा भवेत् पदद्वयं वा भवेत् इत्येवं विचारः कर्तव्यः तर्हि तत् अनयोः लाघवगौरवविचारः करणीयः खलु वृद्धिः आदैच् इति समासे स्वीकृते समासे उद्देश्य अनेकत्वं नास्ति अतः समासविहितत्वात् तस्य उद्देश्य अनेकत्वप्रयुक्तवाक्यभेदो न भवेत् परन्तु अतः आकारेणैव आकारस्य उद्धसंज्ञाविधानेन वाक्यं चरितार्थं समाप्तं पुनः ऐच् इत्यस्य उद्धसंज्ञाविधानार्थम् आवृत्तिः करणीया भवति तद् दोषवारणं भवेत् इति चेत् त्रिपदं सूत्रम् इति उच्यते चेत् अयं क्लेशः अस्ति इति एका शङ्का कृता तस्याः शङ्कायाः समाधानं तु वाक्यभेदः वैदिकवाक्येषु दोषावहः भवति अपूर्वकल्पनं भवति इति कृत्वा पौरुषेयवाक्य पुंवाक्येषु वाक्यभेदः दोषावहः न भवति अतः आवृत्त्या बोधः इति समाधानम् उक्तम् एवमेव प्रकारः प्रौढमनोरमायां हलं च सूत्रविचारेऽपि कृतं हलित्येकदेशस्यैव तन्त्रावृत्त्येकशेषान्यतमाश्रयणमस्तु इति काचन शङ्का कृता तत्र तन्त्रम् आवृत्तिः एकशेषः इत्येत् केषां विषये श्रोतॄणां विषये कः आश्रयणीयः वक्तॄणां विषये का इत्युक्ते वक्तुस्तन्त्रेण एकशेषेण वा उच्चारणं बोद्धुस्तु आवृत्त्या बोधः इति व्यवस्था कृता अत्रापि तादृशी आवृत्तिः स्वीक्रियते अतः आकारः उद्धसंज्ञको भवति ऐजपि उद्धसंज्ञको भवति इत्येवं रीत्या उक्तावपि न काचित् क्षतिः अतः हरदत्तानुसारेण त्रिपदं सूत्रम् इति व्याख्यानम् एवं भट्टदीक्षितानुसारेण द्विपदं सूत्रम् इति व्याख्यानं भवति तत्र लाघवगौरवविचारः नास्ति परन्तु यद्वा इत्यादिना पक्षद्वयमपि भाष्ये स्वीकृतमेव अस्ति अतः वृद्धिः आदैच् इत्यत्र द्विपदं सूत्रम् इति उद्योतकाराणां प्रथमम् आरम्भः तत्र भवति अनन्तरं यद्वा त्रिपदं सूत्रम् इत्यपि तैः उक्तम् अतः द्विपदं वा भवतु त्रिपदं वा भवतु परन्तु भाष्यकाराः कण्ठरवेण त्रिपदं सूत्रम् इति उक्तवन्तः अतः त्रिपदं सूत्रम् इत्यत्रैव तात्पर्यमस्ति इति व्याख्यातृभिः तत्र वर्णितं यः शेखरग्रन्थे अस्माकं गुरुचरणाः सुगृहीतनामानः पेरि वेङ्कटेश्वरशास्त्रिणः गुरुप्रसादशेषस्य व्याख्यानं कृतवन्तः परमगुरवः ताता सुब्रह्मण्यशास्त्रिणः गुरुप्रसादनाम्ना लघुशेखरस्य व्याख्यानं कृतवन्तः तत्रापि त्रिपदम् इदं सूत्रम् इत्यत्रैव तात्पर्यं वर्णितं तैः गुरुचरणैः अतः एवमस्ति पदविभागः पदार्थः कः वृद्धिपदम् अर्थबोधकं वा पदपरं वा इत्यपि विचारः शेखरग्रन्थे वृद्धिशब्दस्य पदपरत्वमेव अर्थपरत्वं नास्ति कुतः इत्युक्ते अर्थस्य आदैच्भिः साकम् अभेदेन अन्वयो न भवति अतः वृद्धिः आदैच् शाब्दबोधः कथं भवति इत्युक्ते आदैचो वृद्धिपदाभिन्नाः इत्येव शाब्दबोधं वर्णयन्ति वैयाकरणाः निपातातिरिक्तनामार्थयोः साक्षात् भेदेनान्वयः अव्युत्पन्नः इति कृत्वा वृद्धिः आदैच् इति पदद्वयप्रतिपाद्यस्य अर्थद्वयस्यापि अभेदेन अन्वयः वक्तव्यः एवञ्च आदैचः वृद्धिपदाभिन्नाः परन्तु आदैचः वृद्धिपदाभिन्नाः कथं भवति सम्बन्धः कः इत्युक्ते अभेदघटितं तादात्म्यं सम्बन्धः इति वैयाकरणानाम् अभिप्रायः अन्यथा साक्षात् अभेदवर्णने वह्निशब्दोच्चारणे मुखदाः प्रसङ्गः इत्यादयः दोषाः आपतन्ति अतः साक्षात् अभेदः न भवति परन्तु अभेदस्यापि तत्त्वं खण्डयिष्यते इति नागेशेन अभेदस्य सम्बन्धत्वं निराकृतम् अतः अत्र तादात्म्यमेव सम्बन्धः शब्दार्थयोः तादात्म्यं सम्बन्धः तत् इतरेतराध्यासं मूलं तादात्म्यम् इति मञ्जूषायामपि तत्र उपपादनं कथञ्च क्रियते एवञ्च प्रकृते शब्दार्थयोः तादात्म्यं सम्बन्धः तादात्म्यञ्च भेदसहिष्णुरभेदः अतः एते दोषाः वह्निशब्दोच्चारणे मुखदाः प्रसङ्गः इत्यादयः दोषाः भेदस्यापि स्वीकारात् वारिताः भवन्ति शब्दार्थयोः तादात्म्यं भवति तत्र उपपादकं किम् इति चेत् रामेति द्व्यक्षरन्नाम मानभङ्गः पिनाकिनः मदभङ्गो रावणस्य शौर्यभङ्गश्च वालिनः इति श्लोकम् उदाहृत्य शेखरकाराः तादात्म्यम् उपपादयन्ति रामेति द्व्यक्षरं नाम मानभङ्गः पिनाकिनः शब्दस्य मानभङ्गहेतुत्वं कथं भवति रामशब्दवाच्यस्य श्रीरामस्य तादृश मनभङ्गहेतुत्वं भवेत्
परन्तु शब्दस्य कथं भवति इत्युक्ते शब्दः अर्थः अभिन्नौ शब्दस्य अर्थस्य च तादात्म्यं भवति। अतः योऽयं शब्दः स एव अर्थः, यो अर्थः स शब्दः इत्येवम् अन्योन्याध्यासः भवति। अतः इतरेतराध्यासमूलकं तादात्म्यं सम्बन्धः इति स्वीकृतं। मञ्जूषायामपि अयमस्ति, एवं शेखरेपि अयं विचारः प्रस्तुतः। एवं च एतावता पदोपभागे विचारः समाप्यते। आदेशो वृद्धिपदाभिन्नाः इति भवति। तदनन्तरं प्रथमः प्रश्नः भाष्यकारैः उद्भावितः, कुत्वं कस्मान् न भवति चोः कुः पदस्येति इति प्रारम्भपङ्क्तिः। कुत्वं कस्मान् चोः कुः इति सूत्रेण पदान्ते चवर्गस्य कवर्गः भवति इति खलु वयं सर्वेपि जानीमः। परन्तु अत्रापि वृद्धिरादैच् इति सूत्रमस्ति। पदान्ते चकारः श्रूयते, तस्य चोः कुः इति कुत्वं भवेत् इति प्रश्नः। परन्तु अयं प्रश्न एव तावद् अनुपपन्नः इति कैयटे उद्योते च महान् विचारः कृतः। तत्र प्रदीपपङ्क्तिं श्रावयामि। अनेकशक्तेः शब्दस्य शक्त्यवच्छेदेन संज्ञनि विनियोगात् नित्यत्वाच्च सर्वसंज्ञानाम् अनुकरणशब्दत्वात् ज्ञातिशब्दत्वाद् वा प्रश्नः इति प्रश्न उपपादनं कृतं। किमर्थम् इदं सर्वम् उक्तम् इति विचारणीयम्। तत्र आदैत् शब्दः आदिरञ्चेन सहेता इति सूत्रेण अन्तिमः वर्णः अन्त्येन इता सहितः आदिः मध्यगानां स्वस्य च संज्ञा स्यादित्यर्थकेन प्रत्याहारेण निष्पन्नः ऐत् शब्दः। तेन साकं द्वन्द्वे कृते आदैत् शब्दः निष्पन्नः। अतः अयं कृत्रिमः शब्दः। परन्तु व्याकरणं तु शब्दानाम् अनुशासकं भवति चेत् तेषां शब्दानाम् इति प्रश्नः कृतः। लौकिकानां वैदिकानां च इति भाष्यकृद्भिः उक्तम्। तत्र वैदिकाः शब्दाः इत्युक्ते वेदे विद्यमानाः शब्दाः। अयं शब्दः वैदिको न भवति। लौकिकः इत्युक्ते लौकिकत्वं नाम लोके अर्थविषयकबोधजनकत्वं लौकिकत्वम्, अर्थप्रत्यायनाय लोके प्रयुक्तत्वम्। अयमपि शब्दः लोके अर्थप्रत्यायनार्थं केनापि न प्रयुज्यते। केवलं शास्त्रीयप्रक्रियानिर्वाहकः शब्दः। अतः अयं लौकिकोऽपि न भवति, अयं वैदिकोऽपि न भवति। अतः लौकिक वैदिक उभयविध शब्द बहिर्भूतत्वात् अस्य शास्त्रप्रमेयत्वमेव नास्ति। अस्य शास्त्रस्य कथं प्रवृत्तिः। एवञ्च आदैत् शब्दे कुत्वं कस्मान् न भवति इति प्रश्न एव असङ्गतः इति अभिप्रायः। अतः प्रश्नस्य उपपादनार्थं काचन प्रक्रिया स्वीकृता। तत्र अयम् आदैत् शब्दः लौकिकः इति साधनीयम्। लौकिकः साधनीयमित्येत् लौकिकत्वं कथं साध्यते इति चेत् शास्त्रीयसंज्ञात्मसमानाधिकरणनित्यत्वात् इति अनुमानं प्रदर्शितम्। अयम् आदैत् शब्दः लौकिकः शास्त्रीयसंज्ञात्मसमानाधिकरणलौकिकत्वात्। तत्र उपपादनं कथं कर्तव्यम् इति चेत् अनेकशक्तेः शब्दस्य शक्त्यवच्छेदेन संज्ञनि विनियोगात् इति आरम्भः। नित्यत्वाच्च सर्वसंज्ञानाम् इत्युक्तं। तत्र चो हेतौ, यतः सर्वसंज्ञानां नित्यत्वम्, अतः अनेकशक्तेः शब्दस्य संज्ञनि विनियोगः क्रियते। तत्र व्याख्याद्वयमस्ति। नित्यत्वाच्च सर्वसंज्ञानाम् इत्यत्र इमे पक्षाः सन्ति। सर्वे सर्वार्थवाचकाः इत्यभ्युपगमः व्याकरणतन्त्रे प्रसिद्धतः भवति। तत्र सर्वे सर्वार्थवाचकाः इति अभ्युपगम्येन सर्वे सर्वार्थवाचकाः भवन्ति चेत् तर्हि इदं संज्ञासूत्रं किमर्थं भवति। संज्ञासूत्रं किं करोति। सर्वे सर्वार्थवाचकाः वृद्धिशब्दः आदेशः अपि बोधयत्येव। तत्र सूत्रेण किं क्रियते इति चेत् संज्ञासूत्रं नियमार्थम् इति एकः पक्षः, विध्यर्थः इति अपरः पक्षः। विध्यर्थम् इदं सूत्रम् इति अपरः पक्षः। तयोः सङ्ग्रहार्थं पङ्क्तिः अनेकशक्तेः शब्दस्य शक्ति अवच्छेदेन संज्ञनि विनियोगात् इति पङ्क्तिः वर्तते। तस्य अर्थः कः। शक्ति अवच्छेदः इत्यस्य अवच्छेदपदार्थः कः, विनियोगात् इत्यत्र विनियोगपदार्थः कः इति तु उद्योते द्वेधा व्याख्यानं दत्तम्। अवच्छेदः इत्यत्र शक्तिसङ्कोचः, विनियोगः इत्यत्र विशेषे नियमः इति अर्थः स्वीक्रियते चेत् नियमपक्षः भवति। शक्तिः वर्तते सर्वे सर्वार्थवाचका इत्यंशोगमेन सर्वेषां शब्दानां सर्वार्थबोधकत्वं सिद्धमेव। परन्तु शक्तिसङ्कोचः भवति। शक्ति अवच्छेदः, अवच्छेदपदस्य सङ्कोचः। शक्तिसङ्कोचेन विशेषे नियमः भवति। अतः अभिमतः एव अर्थः बोधनीयः। अर्थान्तरपरत्वं मास्तु। वृद्धिशब्देन अस्मिन् शास्त्रे आदैचः एव प्रतिपत्तव्याः।
न इतरार्थः इत्येवं शक्तिनियमः भवति। अतः नियमार्थम् इदं सूत्रम् इति अभिप्रायेण संज्ञाशास्त्राणां नियमार्थत्वम् इति पक्षे शक्ति अवच्छेदेन विनिशेषे विनियोगः इति वर्तते। एवं अन्यत्रापि अन्यत्र हरिकारिकासु ग्रन्थेषु वयं पठामः संयोगो विप्रयोगस्य साहचर्यं विरोधिता इत्यारभ्य शब्दार्थस्य अनवच्छेदे विशेषस्मृतिहेतवः इति वर्तते। तत्र अवच्छेदशब्दः प्रसिद्धः प्रयुक्तः। तत्र अवच्छेदः इत्युक्ते सन्देहे सति इत्यर्थः। एवञ्च तत्र तदानीं शक्ति अवच्छेदः विशेषे नियम इत्यत्र को अर्थः इत्युक्ते शक्तिनिश्चयः अवच्छेदपदार्थः। शक्ति अवच्छेदेन शक्तिनिश्चयेन एवं विनियोगः इत्युक्ते फलं बोधितम्। एवञ्च शक्ति अवच्छेदेन संज्ञनि विनियोगात् इत्युक्ते शक्तिनिश्चयफलक उपदेशात् इत्यर्थः वर्णितः। तत्र विषय विनियोगः इत्यस्य उपदेशः। इदं तु संज्ञासूत्राणां विद्यर्थत्वम् इति पदं पक्षं स्वीकृत्य उक्तम्। एवञ्च अज्ञातशक्तिग्राहकत्वेन संज्ञाशास्त्राणां विधित्वे सम्भवति नियमत्वम् अन्याय्यम् इति कृत्वा नियमार्थत्वं परित्यज्य संज्ञासूत्राणां विध्यर्थत्वम् इति स्वीकृतं। तत्र अज्ञातशक्तिज्ञापकत्वं तर्हि सर्वे सर्वार्थवाचकाः इति वर्तते खलु इत्युक्ते सर्वेषु अर्थेषु शब्दानां शक्तिः अस्ति। तत्र विप्रतिपत्तिर्नास्ति। सिद्धे शब्दार्थसम्बन्धे इत्यनेन शब्दाः अर्थाः तयोः सम्बन्धाश्च नित्याः भवन्ति इति उक्तं। सिद्धे शब्दार्थसम्बन्धे लोकतोऽर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः इति वार्तिके इदं सर्वं व्याख्यातमेव। परन्तु तादृशशक्तिः अस्ति इति कृत्वा न उपयोगः। तत्र ज्ञाता भवेत्। शक्तिग्राहकत्वं भवति। संज्ञाशास्त्रेणैव शक्तिग्राहः भवति। अतः शक्तिर्वर्तते। सर्वे सर्वार्थवाचकाः इत्युक्ते सर्वार्थनिरूपिता शक्तिः सर्वशब्देषु वर्तते। परन्तु तद्ग्रहणं कथं भवति? बोद्धृभिः शक्तिग्रहः कथं लभ्यते इति चेत् संज्ञाशास्त्रसहकारेणैव भवति। इत्युक्ते अज्ञातशक्तिग्राहकत्वेन विधित्वं स्वीक्रियते इति शक्त्यवच्छेदेन संज्ञनिविनियोगादित्यस्य अर्थः उक्तः। एतत् सर्वं यदृच्छाशब्दाः सन्ति इति स्वीकृत्य चतुष्टयी शब्दानां प्रवृत्तिः इति तु महाभाष्यकारः इति काव्यप्रकाशे मम्मटाचार्याः वदन्ति। जातिशब्दाः गुणशब्दाः क्रियाशब्दाः संज्ञाशब्दाश्च। संज्ञाशब्दाः एव यदृच्छाशब्दाः। यदृच्छाशब्दानां परिष्कारः कथम् इत्युक्ते शब्दप्रवृत्तिनिमित्तकः शब्दः यदृच्छाशब्दः। प्रवृत्तिनिमित्तं किं भवति इत्युक्ते शब्द एव प्रवृत्तिनिमित्तं भवति। जातिप्रवृत्तिनिमित्तकाः शब्दाः जातिशब्दाः इति उच्यन्ते। गुणप्रवृत्तिनिमित्तकाः गुणशब्दाः उच्यन्ते। क्रियाप्रवृत्तिनिमित्तकाः क्रियाशब्दाः उच्यन्ते। जातिगुणक्रिया अन्यतमस्य प्रवृत्तिनिमित्तत्वं यदा नास्ति शब्दस्यैव प्रवृत्तिनिमित्तत्वं स्वीकृत्य सन्ति। तत्र स्वेच्छया सन्निवेशितः शब्दः यदृच्छाशब्दः इति यदृच्छाशब्दानाम् अर्थः वर्णितः। अयं यदृच्छाशब्दः अत्र शब्द एव प्रवृत्तिनिमित्तम् इति स्वीकृत्य इदं सर्वम् उक्तम्। त्रयी शब्दानां प्रवृत्तिः इति पक्षे का गतिः इति चेत् न सन्ति यदृच्छाशब्दाः। त्रयी शब्दानां प्रवृत्तिः इति पक्षे का गतिः इत्युक्ते तत्र जातिशब्दत्वाद् वा इति हेत्वन्तरं प्रतिपादितम्। आदेशशब्दः लौकिकः जातिशब्दत्वात्, वृद्धिशब्दः लौकिकः जातिशब्दत्वात् इत्येवं रीत्या अनुमानं वक्तव्यं भवति। तर्हि जातिशब्दत्वं कथं भवति इति चेत् न्यायादिशास्त्रेषु प्रसिद्धं जातिस्वरूपम् अन्यत् द्रव्यत्वं गुणत्वम् इत्यादिकं जातिः इति वर्णयन्ति ते। तत्र गुणसमवायिकारणतावच्छेदकतया द्रव्यत्वजातिसिद्धिः इत्येवं रीत्या तत्र जातिसाधनप्रक्रिया प्रदर्श्यते। द्रव्यत्वजातिसाधनम् इत्येवं रीत्या प्रकरणेष्वेव प्रसिद्धं भवति। तत् अत्र तु वैयाकरणाभिमतजातिः व्याकरणजाति वृद्धिः इति शब्देन वृद्धित्वं काचन जातिः इति व्याकरणपरिभाषा प्रसिद्धा जातिः इति एकां प्रक्रिया प्रदर्शिता। अन्यापि प्रक्रिया प्रदर्शिता। अत्र व्याकरणतन्त्रे सत्यासत्यौ तु यौ भावौ प्रतिभावं व्यवस्थितौ सत्यं यत्तत्र सा जातिः असत्या व्यक्तयो मताः इत्येवं रीत्या ब्रह्मसत्तैव जातिः इति पदेन उच्यते। असत्योपाध्यवच्छिन्नं ब्रह्मतत्त्वं द्रव्यशब्दवाच्यम् इत्यादि पस्पशानिकभाष्येपि तत्र वर्णितमस्ति प्रदीपे। एवं ब्रह्मसत्तैव जातिपदेन उच्यते इति एवं रीत्या जातेः स्वरूपान्तरं प्रतिपादितमस्ति। एवञ्च यथा कथञ्चित् अयं शब्दः जातिशब्दः भवति, अतः लौकिकः भवति।
एवञ्च लौकिकशब्दत्वात् शास्त्रप्रमेयत्वमस्ति अतः वृद्धिरादेः सूत्रे चकारस्य कुत्वम् आपाद्यते इति प्रश्नस्य उपपादनम् एतावता कृतम्। समाधानं किमर्थम् इति चेत् भसंज्ञा पदसंज्ञायाः बाधिका भविष्यति। अतः अत्र भसंज्ञा स्वीक्रियते, पदसंज्ञां प्रबाध्य भत्वं स्वीक्रियते। भसंज्ञा कथं वर्तते? यचिभम् इति सूत्रेण यकारादिषु अजादिषु च प्रत्ययेषु परेषु भसंज्ञा विधीयते खलु। अत्र भसंज्ञा कथं भवति इति पुनः प्रश्नः कृतः। अयस्मयादीनि छन्दसि इति वचनेन भसंज्ञा भवति। तर्हि छन्दसि इत्युच्यते न चेदं छन्दः इति भाष्ये एव आनुपूर्वी अस्ति। कथं छन्दसि इत्युच्यते न चेदं छन्दः चेत् छन्दोवत् सूत्राणि भवन्ति। व्याकरणस्य वेदाङ्गत्वेन व्याकरणसूत्राणां छन्दोवत् अतिदेशः, एवञ्च छन्दस्त्वातिदेशः भवति इति कृत्वा अत्रापि छन्दस्त्वमस्ति। अतः उभयसंज्ञान्यपि छन्दांसि दृश्यन्ते। तत्रापि प्रतिपादितं कृतं वृद्धिरादैः इत्यत्र चकारस्य कुत्वं न कृतं। कुत्वाभावे कारणं किम् इत्युक्ते भसंज्ञा। यदि भसंज्ञा भवति तर्हि पदसंज्ञा बाधिता भवति। तदनन्तरं संहितापाठे वृद्धिरादैः जदेन् गुणः इत्यत्र पदसंज्ञान् निमित्तीकृत्य जस्त्वं कृतं। तत् कथं भवति? एवञ्च भसंज्ञा भवेत् चेत् जस्त्वं न भवेत्। यदि पदसंज्ञा भवेत् चेत् तर्हि कुत्वं भवेदेव। अतः कुत्वस्य अप्रवृत्तिः जस्वस्य प्रवृत्तिः यथा स्यात् तथा अस्माभिः यतनीयं। तत् कथं भवति? पदसंज्ञां निमित्तीकृत्य कुत्वम् आपादयितुं शक्यते चेत् भसंज्ञया वार्यते। परन्तु भसंज्ञा एव इति वर्तते। आकटाराधिष्ठकारस्थ भपदसंज्ञादिविषये तु परा अनवकाशा च भवति, सा संज्ञैव भवति, पूर्वसंज्ञा बाधिता भवति इति चेत् पदसंज्ञां बाधित्वा एवं भसंज्ञैव भवेत्। तर्हि कथं भवति चेत् अत्र उभयसंज्ञान्यपि छन्दांसि दृश्यन्ते इति समाधानम् उक्तं। ससुष्ठुभासरुक्पतागणेन इत्यत्र उदाहरणं दत्तं, तद् अन्यदेव। अतः पदत्वात् यस्वं भवति, भत्वात् कुत्वं च न भवति, उभयमपि सिद्धं भवति इति तत् समाधानम् उक्तं। तत्र प्रसिद्धः विचारः आदैच् आकारः ऐकारः औकारश्च वृद्धिसंज्ञा भवन्ति इति। वृद्धिसंज्ञा भवन्ति चेत् तत्रापि विचारान्तरमस्ति मध्ये। प्रथमतः न भवति, अनन्तरं भाष्ये कृतं। प्रत्येकम् आकारः ऐकारः औकारश्च वृद्धिसंज्ञको भवति इति वा, आदैः समुदायः वृद्धिसंज्ञकः भवति इति वा इति सन्देहः प्रदर्शितः। त्रयाणाम् आकारैकार औकाराणां मिलित्वा वृद्धिसंज्ञा विधीयते वा, आकारस्यापि वृद्धिसंज्ञा ऐकारस्यापि वृद्धिसंज्ञा औकारस्यापि वृद्धिसंज्ञा इति प्रत्येकं क्रियते वा इति प्रश्नः उद्भावितः। प्रश्नस्य समाधानं किम्? अतः इत्युक्ते अत्र प्रत्येकं ग्रहणं कर्तव्यम् इति शङ्का उद्भाविता। वृद्धिरादैः प्रत्येकं वृद्धिसंज्ञा वक्तव्या। किमर्थमिदम् इति चेत् यत्र अन्यत्र सहभूतानां कार्यं विवक्षितं तत्र सः ग्रहणं करोति। सः सुपा उभे अभ्यस्तं सः इत्येवं रीत्या यत्र सहभूतानां कार्यं विवक्षितं भवति तत्र सः ग्रहणं करोति। अत्र यदि प्रत्येकं संज्ञा इष्यते चेत् तर्हि प्रत्येकं ग्रहणमपि कर्तव्यम् इति प्रश्नस्य आशयः। समाधानं तु सहसुपा इति सूत्रे सहग्रहणं योगविभागार्थं। सः सुपा इति सुबन्तं सुबन्तेन साकं समस्यते इति न नियमः, परन्तु सः तिङन्तेनापि समासः क्वचित् वर्तते। सुपान् तिङा सुपान् नाम्ना धातुनाथ तिङान् तिङा इति कौमुद्यामेव वर्णितमस्ति। अतः योगविभागार्थं सः ग्रहणं कृतं। तत्र यत्र अन्य अन्तरेणापि सः ग्रहणं तत्र समुदायस्य संज्ञा सिद्ध्यति चेत् तर्हि अन्तरेणापि प्रत्येकग्रहणम् अत्रापि प्रत्येकं संज्ञा सिद्ध्यति इति समाधानम् उक्तम्। तत्रापि लोकप्रसिद्धं दृष्टान्तद्वयं भाष्यकारैः उपपादितं। तत्र देवदत्त यज्ञदत्त विष्णुमित्राः भोज्यन्ताम् इति प्रयोगः। तर्हि समुदिताः भोज्यन्ते वा प्रत्येकं भोज्यन्ते वा? देवदत्तः यज्ञदत्तः विष्णुमित्रस्य प्रत्येकं भोज्यते खलु। प्रत्येकमिति नोच्यते। देवदत्त यज्ञदत्त विष्णुमित्राः भोज्यन्ताम् इत्युक्ते न चोच्यते प्रत्येकम् इति। प्रत्येकं च भुजिः परिसमाप्यते इति भाष्यकारैः उक्तम्। अतः प्रत्येकं वाक्यपरिसमाप्तिः दृश्यते इत्यत्र इदं दृष्टान्ततया अयं वर्णितः। एवं समुदाये वाक्यपरिसमाप्तिः इत्यत्र गर्गाश्चतं दण्ड्यन्ताम् अर्थिरश्च राजानो हिरण्येन भवन्ति न च प्रत्येकं दण्डयन्ति इति गर्गशतदण्डनन्यायः दृष्टान्तत्वेन उक्तः। तत्र तेभ्यः
धनमेव स्वीकर्तव्यं तेषां शारीरहिंसाकरणे पीडने वा ताडने वा तात्पर्यमस्ति अर्थिरश्च राजानः हिरण्येन भवन्ति न च प्रत्येकं दण्डयन्ति समुदाये वाक्यपरसमाप्तिः इत्यस्य तदुदाहरणं दत्तं तर्हि उदाहरणद्वयमपि अस्ति अत्र प्रत्येकमित्येव कथं स्वीक्रियते चेत् लक्ष्यानुसारा व्यवस्था एवञ्च यत्र समुदायस्य ग्रहणं भवति तर्हि तत्र गर्गशतदण्डन्यायः स्वीक्रियताम् यत्र प्रत्येकं विवक्षा अस्ति तत्र देवदत्तयज्ञदत्तविष्णुमित्रा भोज्यन्तामिति न्यायः आश्रीयते एवञ्च तादृशन्यायाश्रयणेन प्रत्येकं वाक्यपरसमाप्तिः इति विषयः अन्यत्र वर्णितः इदानीम् आदैचः वृद्धिसंज्ञा भवन्ति चेत् तत्र आदैचः इत्युक्ते वृद्धिशब्देन विहिताः आदैचः वर्तन्ते वृद्धिशब्देन आकारः विधीयते वृद्धिशब्देन ऐकारः विधीयते वृद्धिशब्देन औकारः अपि विधीयते अन्यत्र उदाहरणेषु वयं पश्यामः तत्र वृद्धिशब्दविहिताः तेषां तु संज्ञा तद्भाविताः इत्युक्ते तेन वृद्धिरित्येवं वृद्धिशब्देन भाविताः विहिताः ये ते वृद्धिशब्देन विधीयमानाः आकारैकाराः तेषामेव ग्रहणं वा आदेश मात्रस्य ग्रहणं वा इति विचारः प्रस्तुतः तत्र उभयोः लाघवगौरव विचारः कः इति चेत् तद्भावितानां ग्रहणं स्यात् चेत् तर्हि स्थलत्रयम् उदाहृतं भाष्यकारैः शालीयः मालीयः इत्यत्र वृद्धलक्षणः छो न प्राप्नोति इत्युक्तं शालायां भवः शालीयः इत्युक्ते शालाशब्दः वृद्धः वृद्धाच्छः इति सूत्रेण छप्रत्ययः इष्यते तत्र वृद्धः इत्येत् वृद्धिर्यस्य अचामादिः तद्वृद्धम् इति वृद्धसंज्ञा विधिता एवञ्च शालाशब्दे शकारोत्तरवर्ती आकारः वृद्धिसंज्ञकः भवेत् चेत् शालाशब्दः वृद्धसंज्ञकः भवति तदानीं शालाशब्दात् छप्रत्ययः कर्तुं शक्यते परन्तु भवद्भिः वृद्धिरादेः सूत्रे तद्भावितानामेव वृद्धिसंज्ञा विधीयते इति तद्भावितानामेव ग्रहणं स्वीक्रियते चेत् तर्हि शालाशब्दे शकारोत्तरवर्ती आकारः वृद्धि विधानपूर्वकं निष्पन्नः न भवति स्वाभाविकः आकारः एवञ्च तत्र वृद्धिसंज्ञा न भवति शालाशब्दः वृद्धः न भवति अतः वृद्धलक्षणः छप्रत्ययः न सिद्ध्यति इति एकं दोषणम् उक्तम् अनन्तरम् आम्रमयं शालमयम् इत्यत्र वृद्धिलक्षणः फिन् न मयट् न भवति एवम् आम्रगुप्तायनिः शालगुप्तायनिः इत्यत्र वृद्धिलक्षणः फी न प्राप्नोति इत्यपि दोषणान्तरम् उक्तम् तत्र नित्यं वृद्धशरादिभ्यः इत्यपि अस्ति एवं प्राचाम् अवृद्धात् फिन् बहुलम् इत्यपि अस्ति अत्र स्वारस्यं छायाटीकायाम् उद्योते पश्यामः अत्र शालीयः मालीयः इति प्रत्युदाहरणं दत्तं तत्र इति शब्दः प्रयुक्तः तद्भावितग्रहणे तद्भावितानां ग्रहणं चेत् तर्हि शालीयो मालीय इति वृद्धलक्षणश्चो न प्राप्नोति तर्हि इति शब्दः प्रयुक्तः आम्रमयं शालमयम् आम्रगुप्तायनिः शालगुप्तायनिः इत्यत्र तु इति शब्दः न प्रयुक्तः तत्र किं स्वारस्यम् इति तु व्याख्याने वर्णितमस्ति एषा भाष्यकाराणाम् एषः शैलीसिद्धः सम्प्रदायः यत् प्रत्युदाहरणबाहुल्ये यत् प्रत्युदाहरणोत्तरम् इति शब्दप्रयुक्तः प्रयुज्यते तत्रैव भाष्यकाराणां निर्भरः इति सम्प्रदायः अस्ति शैलीसिद्धः सम्प्रदायः अयम् एवञ्च शालीयः मालीयः इत्यत्र इति शब्दः श्रूयते अतः तदेकमेव प्रत्युदाहरणम् अनन्यथा सिद्धं भवति इतराणि उदाहरणानि तु अन्यथा सिद्धानि भवन्ति इति अस्य ग्रन्थस्य अभिप्रायः इति टीकायाम् अस्ति विवृतमस्ति कथं विवृतम् इत्येतत् फिन् भवतु फी भवतु मयट् चेत् तर्हि वृद्धलक्षणः मयट् न भवति इति चेत् तर्हि मयट् प्रत्ययान्तरम् अन्यथा अपि मयट् भवति एवं वृद्धलक्षणः फी न भवति चेत् प्राचाम् अवृद्धात् फिन् बहुलम् इति फिन् प्रत्ययः भवेत् रूपसाधनं तु भवत्येव अतः वृद्धसंज्ञा मा भूत् वृद्धसंज्ञां विनापि आम्रगुप्तायनिः इति रूपसिद्धिर्भवति अतः तायोः रूपयोः अन्यथा साधनं भवति इति शालीयः मालीयः इत्येतदेकमेव प्रमुखं प्रत्युदाहरणं भवति इति तत्र स्वारस्यमुक्तं तर्हि आदेशमात्रस्य ग्रहणं कथं भवति इति चेत् आदेशमात्रस्य ग्रहणपक्षे दोषप्रदर्शनं सर्वो भासः सर्वभासः इति उक्तं सर्वः भासः कर्मधारयसमासः सर्वभासः तत्र उत्तरपदवृद्धौ सर्वञ्च इति स्वरः उत्तरपदवृद्धौ सर्वञ्च इति स्वरः प्राप्नोति
भासः इत्यत्र भकारोत्तरवर्ती आकारः आकारः तत्र सामान्य आदेश मात्रं भवति तस्यापि वृद्धिसंज्ञा वहते चेत् नित्यं उत्तरपदवृद्धौ सर्वञ्च उत्तरपदवृद्धौ इत्यस्य उत्तरपदं वृद्धिर्न भवति किल वृद्धिमत् उत्तरपदे इति अर्थः वर्णनीयः एवञ्च वृद्धिमति उत्तरपदे उत्तरपदवृद्धं च सर्वञ्च इति स्वरः प्राप्नुयात् एवञ्च सर्वभासः इत्यत्रापि अयं स्वरः प्राप्नोति इति दोषः उक्तः एवं दोषान्तरमप्युक्तं तावती भार्या यस्य सः तावत् भार्यः यावती भार्या यस्य सः यावत् भार्यः इत्यत्र तावती यावती इति शब्दौ तत्र तत्शब्दात् परिमाणार्थे वतु प्रत्ययः आसर्वनाम्नः इति आकारादेशः तावत् शब्दः तावती तत्र पुंवद्भावः भवति पुंवद्भावे कर्तव्ये वृद्धिनिमित्तस्य च तद्धितस्य रक्तविकारे इति पुंवद्भावप्रतिषेधः अस्ति एवञ्च तावती इत्यत्र वतु प्रत्ययः वृद्धिनिमित्तं भवति वा न वा इति विचारः करणीयः चेत् आसर्वनाम्नः इति सूत्रेण विहितस्य आकारस्य वतु प्रत्ययः निमित्तं भवति आकारोपि आदेशमात्रस्य वृद्धिसंज्ञा भवेत् चेत् आकारोपि वृद्धिर्भवति तस्य निमित्तं भवति वतु प्रत्ययः एवञ्च वृद्धेर्निमित्तं यस्तथितः आजादिरनपत्यार्थप्राग्देवीयः तदन्तस्य इत्येवं रीत्या वर्णितत्वात् तावती इति शब्दस्यापि पुंवद्भावः न भवेत् अतः तावद्भार्यः इति प्रयोगः न सिद्ध्येत् इति दोषणं दत्तम् अतः आदेशमात्रस्य ग्रहणम् अभूत् परन्तु तद्भावितानामेव ग्रहणम् इति पक्षे तु अयं दोषः न भवति सर्वभासः इत्यत्र भकारोत्तरवर्ती आकारो वा तावती भार्या इत्यस्य तावत् शब्दे आकारो वा तच्छब्दस्य आसर्वनाम्नः इति विहितः आकारो वा वृद्धिसंज्ञापूर्वकं वृद्धिशब्देन विधीयमाना वृद्धिर्न भवति आकारः भवति इत्येव उच्यते परन्तु वृद्धिर्भवति इति नोच्यते एवञ्च वृद्धिशब्देन विधीयमानवृद्धिरभावात् तत्र वृद्धिनिमित्तत्वं नास्ति इति निषेधो न भवेत् पुंवद्भावः भवति तावद्भार्यः इति प्रयोगः सिद्ध्यति इति तस्मिन् पक्षे इदं दोषणद्वयं निराकर्तुं शक्यते परन्तु आदेशमात्रस्य ग्रहणम् इति स्वीकृते चेत् दोषद्वयम् अस्ति इति शङ्कायाः तात्पर्यमस्ति परन्तु न भवति तत्र अर्थान्तरं वर्णितं सर्वभासः इत्यत्र उत्तरपदवृद्धौ सर्वञ्च इत्यत्र अर्थः कः वृद्धिमत्युत्तरपदे इति सामान्यतः भवद्भिः अर्थः वर्णितः वृद्धिमत्युत्तरपदे इत्येवम् अर्थः स्वीक्रियते तर्हि सर्वकारकः इत्यत्रापि कारकशब्दे वृद्धिशब्देन विधीयमाना वृद्धिरेव भवति खलु अचोयनिति सूत्रेण वृद्धिः एवञ्च वृद्धिशब्दपूर्वकं वृद्धिविधानं भवति तत्रापि अयं स्वरः आपादितुं शक्यते तत्र वारयितुं न शक्यते अतः सूत्रस्य अर्थान्तरं करणीयम् उत्तरपदवृद्धौ सर्वञ्च इत्यत्र कः अर्थः चेत् उत्तरपदस्य इत्येवं प्रकृत्या या वृद्धिः सा वृद्धिः उत्तरपदवृद्धिः इति विवक्ष्यते एवञ्च उत्तरपदाधिकारे या वृद्धिः वर्तते सैव वृद्धिः उत्तरपदवृद्धिः तस्या तादृशवृद्धिमत्युत्तरपदे परतः एव अयं स्वरः भवेत् एवञ्च सर्वभासः इत्यत्र आकारः तावत् वृद्धिरेव न भवति सर्वः कारकः इत्यत्रापि अचोयनिति सूत्रेण विधीयमाना वृद्धिः उत्तरपदाधिकारे विहिता वृद्धिर्न भवति अतः उत्तरपदस्य इत्येवं प्रकृत्य या वृद्धिर्विधीयते तत्र एव अयं स्वरः अवश्यं च एतदेवं वक्तव्यं सर्वः कारकः सर्वकारकः इत्येतदर्थम् इत्येवम् इदम् अर्थवर्णनम् एतस्य उदाहरणस्य कृते एव न कर्तव्यं परन्तु सर्वः कारकः इत्यत्र दोषवारणार्थम् इदं व्याख्यानम् आवश्यकं तेनैव व्याख्यानेन सर्वभासः इत्यत्रापि दोषवारणं भवति इति प्रथमदोषः निराकृतः तावद्भार्यः यावद्भार्यः इत्यत्र तत्रापि वर्तते वृद्धिनिमित्तस्य च तद्धितस्य रक्तविकारे इति पुंवद्भावप्रतिषेधः भवति इति खलु भवता उच्यते परन्तु तत्रापि समाधानमस्ति वृद्धिनिमित्तस्य इत्यत्र वृद्धेर्निमित्तं वृद्धिनिमित्तं तस्य इति व्याख्यानं न क्रियते परन्तु वृद्धेः निमित्तं यस्मिन् सः अयं वृद्धिनिमित्तम् इति वृद्धेः निमित्तम् इत्यत्र किति नीति इति च परे वृद्धिर्विधीयते इति च इति वृद्धिः भवति अचोयनिति इति वृद्धिर्भवति एवञ्च वृद्धेर्निमित्तम् इत्युक्ते ककारः भवति यकारः भवति नकारः भवति एवञ्च वृद्धेर्निमित्तं यस्मिन् सः अयं वृद्धिनिमित्तः कश्च वृद्धेर्निमित्तं ककारः यकारः नकारो वा तद्घटितप्रत्यय एव वृद्धिनिमित्तप्रत्ययेन स्वीकार्यः वतुप्रत्ययस्तु तादृशः न भवति
एवञ्च तावद्भार्यः इत्यत्र आकारः यद्यपि वृद्धिसंज्ञकः भवेत् परन्तु सः तत् प्रत्ययस्तु वतुप्रत्ययः। वतुप्रत्यये ककारः नकारः यकारो वा अनुबन्धरूपेण नास्ति। अतः वृद्धेर्निमित्तं यस्मिन् सः अयं वृद्धिनिमित्तः इत्यत्र इति व्याख्यानस्वीकारे तत्र दोषः वार्यते, कुमुद्भावप्रतिषेधो न भवति इति एकं समाधानम् उक्तम्। अथवा वृद्धिनिमित्तस्य इत्यत्र वृद्धेर्निमित्तमिति न भवति, परन्तु बहुवचनान्तविग्रहं स्वीकृत्य वृद्धीनां निमित्तं वृद्धिनिमित्तम् इति व्याख्यानं कुर्मः। वृद्धीनां निमित्तं तु वृद्धीनाम् इत्युक्ते सर्वविधवृद्धेः इत्यर्थः। एवञ्च आकारस्य ऐकारस्य औकारस्य च निमित्तभूतः यः प्रत्ययः सः प्रत्ययः स्वीकर्तव्यः। वतुप्रत्यये परे केवलम् आकारः विहितः सर्वनाम्नः इति सूत्रेण, परन्तु ऐकारस्य औकारस्य च निमित्तं न भवति वतुप्रत्यये। एवञ्च वृद्धीनां निमित्तं वृद्धिनिमित्तं कस्य पुनर्वृद्धीनां निमित्तं यस्त्रयाणाम् आकारैकारौकाराणां कृत्स्नायाः वृद्धेः निमित्तं यः प्रत्ययः स एव ग्राह्यः। अतः वृद्धिनिमित्तपदेन वतुप्रत्ययः गृहीतुं न शक्यते इति तावती भार्या यस्य सः तावद्भार्यः यावद्भार्यः इत्यादौ दोषः न भवति इति समाधानान्तरम् उक्तम्। एवञ्च आदेश मात्रस्य ग्रहणपक्षे दोषद्वयमपि वारितम्। तद्भावितपक्षे तु शालीयः मालीयः इति न सिद्ध्यति इति प्रत्युदाहरणं तु स्थिरं भवति। अतः तद्भावितपक्षः दोषग्रस्तः, आदेश मात्रस्य ग्रहणम् इति पक्षः सिद्धान्तसिद्धः। एवञ्च वृद्धिसंज्ञा भवति इति चेत् यत्र कुत्रापि विद्यमानस्य आकारस्य ऐकारस्य औकारस्य सर्वस्यापि वृद्धिसंज्ञा भवत्येव। वृद्धिशब्देन विधीयमानाः वृद्धयः एव न स्वीकार्याः इति भवति। तर्हि अन्यत्रापि विचारः अस्ति, अन्योन्याश्रयः भवति। वृद्धिशब्देन आकारैकारौकाराः विधीयन्ते, आकारैकारौकाराणां वृद्धिसंज्ञा विधीयते इति सतो वृद्ध्यादिशसंज्ञाभावात् शब्दे वृद्धिशब्देन च विहितत्वात्। एवञ्च स्थितानाम् आकारैकारौकाराणां वृद्धिसंज्ञा क्रियते, वृद्धिसंज्ञया च एते भाव्यन्ते। परस्परमेतद् अन्योन्याश्रितं भवति खलु, अन्योन्याश्रयः दोषः इति काचन शङ्का कृता। तस्य समाधानं किमर्थं कथं क्रियते इति चेत् सिद्धं तु नित्यशब्दत्वात्। व्याकरणतन्त्रे शब्दाः नित्याः भवन्ति, नित्यानां शब्दानां संज्ञामात्रम् इदानीं क्रियते, संज्ञया न ते भाव्यन्ते, ते तु सिद्धा एव, परन्तु तेषां वृद्धिसंज्ञा इदानीं विधीयते। तर्हि शास्त्रं किमर्थं ते इतः पूर्वमेव सिद्धा भवन्ति चेत् इतः शास्त्रं किमर्थम् इति चेत् शास्त्रं तु निवर्तकत्वात् सिद्धम् इति समाधानान्तरम् उक्तम्। तत्र एवम् अत्र अन्यत्र विचारान्तरं प्रधानतया श्रूयते, इदं संज्ञासूत्रमिति कथं निर्णेतुं शक्यते। वृद्धिरादैच् इति सूत्रमस्ति। अत्र बहुधा अर्थवर्णनं कर्तुं शक्यते। षट्पक्षी इति षट्पक्षाः प्रदर्शिताः पूर्वपक्षरूपेण। इदम् अनर्थकं भवेत् इति एका शङ्का, अथवा प्रयोगनियमार्थं भवेत्, अथवा साधुत्वबोधनार्थं भवेत्, अथवा आदेशविधायकं भवेत्, आगमविधायकं भवेत्, पूर्वनिपातनियमार्थं वा भवेत्, विशेषणविशेष्यभावबोधकं वा भवेत् इति अकारान्तरेण प्रश्नाः कृताः। ते सर्वे विधयः, ते सर्वे प्रकाराः निराकृताः संज्ञासंज्ञनावेव इति साधनीयं भवति। अतश्च प्रथमतः शङ्का कथमुद्भाविता चेत् संज्ञाधिकारः संज्ञासम्प्रत्ययार्थः इति वार्तिकम्। संज्ञाधिकारः कर्तव्यः, किमर्थं? संज्ञासम्प्रत्ययार्थः। संज्ञा इत्येष सम्प्रत्ययः, अयः संज्ञा कृता इति ज्ञानं यथा स्यात् तथा अथ संज्ञा इत्येवं प्रकृत्य वृद्धिरादैच् अदेङ्गुणः इत्यादीनि सूत्राणि पठितव्यानि इति प्रश्नः। किञ्च इतरथा हि संज्ञाधिकारः न कृतश्चेत् तर्हि असम्प्रत्ययः, यथा लोके अक्रियमाणे संज्ञाधिकारे आदैचां वृद्धिसंज्ञा कृता इति संज्ञा न गृह्यते इति। तर्हि इदानीम् अस्मिन् पक्षे बहुसूत्रम् अनर्थकं स्यात् इति लोक उदाहरणं दत्तं। लोके तु सार्थकवाक्यानि निरर्थकवाक्यानि च दृश्यन्ते। लोके गामभ्याज शुक्लां दण्डेन इति अर्धवद्वाक्यम्। अर्धवद्वाक्यम् इत्यस्य अर्थः इत्युक्ते परस्पर अन्वित अर्थबोधकपदघटितवाक्यम् इत्यर्थः। यस्मिन् वाक्ये पदानि अन्वितार्थानि भवन्ति तादृशं वाक्यं सार्थकम् इत्युच्यते। दशदाडिमानि षडपूपाः कुण्डबजाजनं फललपिण्डः
अर्धोरकम् एतत् कुमार्याः स्पय्यकृतस्य पिता प्रदुषीणः इति तु अनर्थकपदसमुदायः। इदं वाक्यम् अनर्थकम्। कुतः इत्युक्ते परस्परम् असम्बन्धार्थानि पदानि श्रूयन्ते, सम्बन्धः नास्ति, पदार्थसम्बन्धः न भवति, अतः इदम् अनर्थकं वाक्यम् इति द्वयमपि प्रदर्शितम्। एवञ्च लोके अर्थवन्ति वाक्यानि दृश्यन्ते, अनर्थकानि च वाक्यानि दृश्यन्ते। तद्वत् अत्र पाणिनीयतन्त्रेपि इको एनचि इत्यादि अकस्वर्णे दीर्घः इको एनचि इत्यादीनि सूत्राणि सार्थकानि भवेयुः। वृद्धिरादेः तु अनर्थकं भवेत् इति प्रश्नः आशयः। तथा न तत्र समाधानमुक्तं न यथा लोके तथा न व्याकरणे। व्याकरणे तु प्राङ्मुखः उपविश्य आचार्यः प्राङ्मुखः उपविश्य महता प्रयत्नेन सूत्राणि प्रणयति स्म। तत्र वर्णेनापि अनर्थकेन न भवितव्यं, किं पुनर्यथा सूत्रेण इति सन्दर्भे प्रकटके भाष्यकारैः एकमपि अक्षरम् अनर्थकं न भवेत्, अस्मिन् वर्णेनाप्यनर्थकेन न भवितव्यं, किं पुनर्यथा सूत्रेण इति अन्यत्रापि उक्तम्। वृद्धिरादैः सूत्रं सर्वम् अनर्थकं भवति इति वक्तुं न शक्नुमः। तत्र महर्षिप्रणीतत्वात् महता प्रणिधानेन सूत्राणां प्रणयनात् तत्रापि प्रथमतः आदिमं सूत्रमिति कृत्वा तत्रैव अनर्थकं सूत्रं कथं भवति? अतः सूत्रस्य अनर्थक्यं सर्वथा परिहृतम्। अतः अनर्थकं न भवति, सार्थकमेव भवेत्। कथं भवति? संज्ञा इति न ज्ञायते इति चेत् अन्यत्रापि शङ्कान्तरमपि कृतं। संज्ञा संज्ञा असन्देहश्च इति वार्तिकान्तरं, द्वितीयं वार्तिकं। संज्ञाधिकारः संज्ञा सम्प्रत्ययार्थः इति प्रथमं वार्तिकं, शङ्का प्रतिपादकं। तत् इतरथा ह्यसम्प्रत्ययो लोके इति शङ्कायाः उपपादकं वचनान्तरं। संज्ञा संज्ञासन्देहश्च वक्तव्यः। का संज्ञी कस् संज्ञा का संज्ञा कस् संज्ञी इति तु ज्ञातव्यं भवति। वृद्धिशब्दस्य आदैचः इति संज्ञा वा आदैचां वृद्धिः इति संज्ञा वा का संज्ञाबोधकं पदं किं संज्ञावाचकं पदं किम् इत्यत्र अपि व्यवस्था न भवति इति कृत्वा संज्ञा संज्ञासन्देहश्च वक्तव्यः इति प्रश्नद्वयं कृतं कार्तिककारैः। तत्र समाधानमुक्तम् आचार्य आचारात् संज्ञा सिद्धिः इति समाधानम्। आचार्याणाम् आचारः नाम व्यवहारः, व्यवहारात् संज्ञा इति सिद्ध्यति, संज्ञा संज्ञा संदेहोऽपि सिद्ध्यति। सिचिवृद्धिः परस्मैपदेषु इति सूत्रमस्ति, तत्र वृद्धिशब्दः प्रयुक्तः। उदाहरणे आकार इकार उकारान् उदाहरन्ति। एवञ्च आचार्याणां व्यवहारात् वृद्धिशब्दः संज्ञा आदैचः संज्ञिनः इति सिद्ध्यति। एवं व्यवहारादेव लोकेऽपि प्रयोगः दृश्यते। देवदत्ता इति कश्चन नाम दत्तं, तत्र सर्वे माता मात्रा पित्रा वा संज्ञा कृता, सर्वेपि व्यवहरन्ति। इयं देवदत्ता अस्य संज्ञा देवदत्त इति व्यवहारः क्रियते खलु। तत्र अनेके उपायाः प्रदर्शिताः। अनाकृतिः संज्ञा आकृतिमन्तः संज्ञिनः इति एकम्। पूर्वोच्चारितः संज्ञा पूर्वोच्चारितः संज्ञी उत्तरोत्तर उच्चारिता संज्ञा इति एकं। लिङ्गेन वा इति एवम् आकृतिमन्तः संज्ञिनः अनाकृतिः संज्ञा इत्यपि विवरणं दत्तम्। अतः लोकेऽपि आकृतिमतः मांसपिण्डस्य देवदत्त इति संज्ञा क्रियते। संज्ञायाः आकृतिः न भवति, संज्ञिनः देवदत्तस्य तु आकृतिः अस्ति। एवञ्च आकृतिमन्तः संज्ञिनः अनाकृतिः संज्ञा भवति इति एका युक्तिः। एवं पूर्वोच्चारितः पूर्वोच्चारणम् उत्तरोच्चारणम् इत्यत्रापि काचन युक्तिः प्रदर्शिता, परन्तु तत्रापि प्रश्नः कृतः अदेङ्गुणः भूवादयो धातवः इत्यत्र सर्वत्रापि रीतिः अन्यादृशी वर्तते। वृद्धिरादैः इत्यत्र तावत् अन्यादृशी रीतिः अस्ति। लोके वयं शास्त्रेषु पठामः उद्देश्यवचनं पूर्वं विधेयस्य च ततः परम्, यच्छब्दयोगः प्राथम्यमित्याद्युद्देश्यलक्षणम् इत्यादिकं दृश्यते खलु। अतः उद्देश्यवाचकं पूर्वं प्रयुक्तव्यम्। एवञ्च आदैः वृद्धिः इति वक्तव्ये वृद्धिरादैः इति कथमुक्तं, किमर्थमुक्तम् इति प्रश्नः कृतः। एतदेकम् आचार्यस्य मङ्गलार्थं दृश्यताम् इति समाधानम् उक्तम्। महतः शास्त्रौघस्य मङ्गलार्थं वृद्धिशब्दम् आदितः प्रयुज्यन्ते। मङ्गलादीनि मङ्गलमध्यानि मङ्गलान्तानि च शास्त्राणि प्रथन्ते। अध्येतारश्च वृद्धियुक्ता यथा स्युः इत्येतदर्थम् अस्मिन्नेव सूत्रे विधेयवाचकं पदं प्रथमतः उक्तम्, उद्देश्यवाचकः आदेशः वचनः आदेशः अनन्तरं प्रयुज्यन्ते। अन्यत्रापि एकं प्रत्युदाहरणानन्तरं तत्र व्यभिचारप्रदर्शकस्थलम् अपि प्रदत्तम्। अपृक्त एकाल् प्रत्ययः इति सूत्रम् अस्ति।
तत्रापि संज्ञावाचकशब्दस्यैव प्राथम्यमस्ति। तत्र का गतिः? तत्र मङ्गलार्थमिति न वक्तव्यं खल। तत्र अपृक्त एकाल् प्रत्ययः इत्यत्र का गतिः इति पृष्टम्। तत्र अयं नियमः सार्वत्रिको न भवति इति ज्ञाप्यते तेन। एवञ्च उद्देश्यवचनं पूर्वं विधेयस्य च ततः परम् इति तु सामान्यतः नियमः स्वीक्रियते। कदाचित् वैपरीत्येनापि भवितुमर्हति। अस्य सार्वत्रिकत्वाभावे गमकं भवति अपृक्त एकाल् प्रत्ययः इति सूत्रम् इति तत्रापि गतिः वर्धिता भवति। एवञ्च संज्ञासंज्ञावेव इति कथमुच्यते इति प्रश्नः। एवं तर्हि तत्र संज्ञा इत्युक्ते अनाकृतिसंज्ञा आकृतिमन्तः एवञ्च आकृतिमन्तः आकार इकार उकाराः, वृद्धिशब्दः अनाकृतिः। अतः वृद्धिः इति संज्ञावाचकमेव पदम्। आकृतिमन्तः आकार इकार उकाराः संज्ञिनः भवन्ति इत्येवं कर्तुं शक्यते इति एकं दत्तं। परन्तु इदानीं संज्ञासंज्ञावेव इति नियमः नास्ति। कुतः इति चेत् साधुत्वान्वाख्यातनार्थम् इदं सूत्रं भवतु। वृद्धिरादैच् इति सूत्रमस्ति। वृद्धिशब्दः साधुः, आदैच् शब्दः साधुः इति साधुत्वबोधनार्थम् इदं सूत्रं भवतु इति अपरा आशंका कृता भाष्ये। तर्हि तच्च समाधानम् इत्युक्ते वृथिरस्मै अविशेषेण उपदिष्टः धातुपाठे, तस्मात् भावे क्तिन् प्रत्ययः। अतः कृतम् अनयोः साधुत्वम्। अत्रैव भाष्यपङ्क्तिः अनयोः इत्यत्र द्विपदं व्याख्यानं द्विपदं सूत्रम् इति पक्षे कृतमनयोः साधुत्वम्। अनयोः इत्युक्ते अनयोः पदयोः वृद्धिः इति पदस्य साधुत्वं कृतं। कुत्र कथं साधुत्वम् इत्युक्ते वृधुधातुः धातुपाठे उपदिष्टः, तिन् प्रत्ययः प्रत्ययविधानसूत्रेण उपदिष्टः, एवञ्च वृथिरस्मै अविशेषेण उपदिष्टः धातुपाठे, तस्मात् तिन् प्रत्ययः वृद्धिशब्दः साधुः इति प्रकृतिप्रत्ययविभागपूर्वकं साधुत्वम् उपदिष्टं भवति। एवम् आदेच् शब्दोऽपि उपदिष्टः अक्षरसमाम्नाये प्रत्याहारे सर्वत्रापि ज्ञातुं शक्यते। एवञ्च तत्रापि साधुत्वबोधनार्थम् इदं न वक्तव्यम्। अतः वृद्धिरादैच् इति सूत्रं वृद्धिशब्दः साधुः आदैच् शब्दः साधुः इत्येतद् बोधनार्थं न प्रयुक्तं। तर्हि त्रिपदं व्याख्यानम् इत्यत्र ई कृतमनयोः साधुत्वम् इति भाष्यस्य का गतिः इति शङ्का अवशिष्यते। अतः त्रयम् इत्युक्तं चेत् तर्हि अनयोः साधुत्वं कृतम् इति अनयोः द्विवचननिर्देशः कथं भवति इति शङ्का अस्ति। तर्हि अनयोः इत्यत्र अनयोः खण्डयोः इत्यर्थकम् इति व्याख्यानं दत्तम्। अनयोः पदयोः इति मास्तु, अनयोः उद्देश्यभागः एकः विधेयकोटिः अन्यदिति, एवञ्च अनयोः खण्डयोः साधुत्वं कृतम् इत्येवं व्याख्यातव्यं भवति। अतः न कापि प्रतिपत्तिः इति तत्र समाधानं प्रतिपादितमस्ति। एवं तर्हि प्रयोगनियमार्थं भवतु इति काचन शङ्का। वृद्धिशब्दः प्रथमं प्रयोक्तव्यः, आदेच् शब्दः अनन्तरं प्रयोक्तव्यः, वृद्धिशब्दात् परे आदेचः प्रयोक्तव्यः इत्येवं प्रयोगनियमः आरभ्यते इति चेत् तथा न भवति। व्याकरणशास्त्रे कदाचित् उपसर्जनं पूर्वं प्रथमानिर्दिष्टं समास उपसर्जनं पूर्वम् इत्यादिषु अथवा राजदन्तादिषु परम् इत्यत्र परत्वेन निपातम्। एवं क्वचिदेव तादृशप्रयोगनियमः अस्ति, सर्वत्र प्रयोगनियमः नास्ति। देवदत्तः गच्छति गच्छति देवदत्तः इत्येवं पौर्वापर्यमस्ति। पदानि उत्सृज्यन्ते तेषां यथेष्टमभिसम्बन्धो भवति। आहरपात्रं पात्रमाहरयति इति पस्पशायां भाष्यकारेणेव वर्णितमस्ति। अतः प्रयोगनियमः अत्र नारभ्यते। संस्कृत्य पदानि उत्सृज्यन्ते तेषां यथेष्टम् अभिसम्बन्धो भवति। तद्वत् वृद्धिरादैच् इति वा भवतु आदैच् वृद्धिरिति वा भवतु, को दोषः? प्रयोगनियमार्थम् इदं शास्त्रं नारभ्यते इति वर्ण्यते। कदाचित् तु प्रयोगनियमः अस्ति। उपसर्गाः ते प्राग् धातोः प्रागेव प्रयोक्तव्याः, तादृशनियमः अस्ति। एवं प्रकृतिः प्रत्ययः परश्च, प्रकृतेः पर एव प्रत्ययो भवेत्। प्रत्ययः प्रथमं प्रयुज्यते अनन्तरं प्रकृतिः इति न वक्तव्यं। प्रत्ययः परश्च इति विहितत्वात् तादृशस्थलेषु एव प्रयोगनियमः। अन्यत्र पदानां विषये प्रयोगनियमः न भवति। पदानां यथेष्टं सम्बन्धः भवितुमर्हति इति समाधानम् उक्तं। तर्हि आदेशास्तर्हि भवन्ति इमे वृद्धिशब्दस्य आदेशः आदेशाः इति वक्तुं शक्यते वा इति चेत् सापि शङ्का निराक्रियते। कुतः इत्युक्ते यत्र यत्र आदेशविधानं तत्र षष्ठीं पश्यामः। षष्ठीनिर्दिष्टस्यैव आदेशाः विधीयन्ते। न चत्र षष्ठीं पश्यामः
वृद्धेः आदेशः इत्युच्यते चेत् तर्हि वृद्धिशब्दस्य आदेशः आदेशः भवन्ति इति वक्तुं शक्नुमः। परन्तु वृद्धिशब्दात् षष्ठी न दृश्यते, अतः षष्ठीनिर्देश अभावात् आदेशपक्षः अपि निराक्रियते। तर्हि आगमपक्षः भवतु, वृद्धिशब्दस्य आदेशः आगमः भवतु इत्यपि शङ्का क्रियते चेत् आगमलिङ्गं पश्य। आगमलिङ्गं नाम तत्रापि षष्ठीनिर्देशः भवति, आगमलिङ्गमपि दृश्यते। आगमलिङ्गं नाम ककारः नकारः यकारः इत्यादि, कित् कित् मित् लि इत्यादयः इत्संज्ञकवर्णाः वर्तन्ते चेत् तर्हि तस्य आगमत्वं ज्ञापयन्ति ते। परन्तु नखल्षष्ठीं नापि आगमलिङ्गं पश्यामः इति भाष्यकाराः वर्णयन्ति। अत्र वृद्धिरादेशितसूत्रे षष्ठी न भवति, आगमलिङ्गमपि न भवति, अतः इदम् आगमविधायकं सूत्रम् इति वक्तुं न शक्यते। तर्हि किं भवति इति चेत् इदं तु पश्यामः, वृद्धिः आदैच् इति पदद्वयमपि एकविभक्तिकं श्रूयते, समानविभक्तिकत्वम् अस्ति। समानविभक्तिकत्वं सामानाधिकरण्यं, समानाधिकरण्यं च एकार्थबोधकत्वम्। एवञ्च समानविभक्तिकत्वे सामानाधिकरण्यं नाम एकविभक्तिकत्वे सति एकार्थबोधकत्वम् अत्र दृश्यते। इदं कुत्र भवितुमर्हति इति विचारः कृतः। द्वयोश्च एतद्भवति, विशेषणविशेष्ययोर्वा संज्ञासंज्ञिनोर्वा। विशेषणविशेष्ययोः समानविभक्तिकत्वं समानार्थबोधकत्वं भवतु। एवं संज्ञासंज्ञिनोरपि समानविभक्तिकत्वं समानाधिकरणत्वं च भवितुमर्हति। यत्र विशेषणविशेष्यभावः वक्तुं शक्यते वा इति विचार्यते। परन्तु तत्र नियमः अस्ति, प्रतीतपदार्थकयोर्लोके विशेषणविशेष्यभावः। लोके यस्मात् पदात् अर्थः लोके प्रसिद्धः प्रतीयते तयोर्विशेष नीलोघटः इत्युक्ते नीलपदार्थः घटपदार्थः प्रसिद्धः, तयोर्विशेषणविशेष्यभावः अस्तु। परन्तु अत्र आदैच्छब्दः लोके प्रसिद्धः न भवति। तर्हि वृद्धिशब्दस्य आदैच्छब्दस्य च विशेषणविशेष्यभावः कथं भवति? द्वयोर्हि प्रतीतपदार्थकयोः लोके विशेषणविशेष्यभावः। अत्र तु आदैच्छब्दः न प्रतीतपदार्थकः, अतः विशेषणविशेष्यभावः न भवति। किन्तु किमर्थम्? आनर्थक्यं तु सर्वदा परिहृतम्। अतः अगत्य संज्ञासंज्ञिनावेव इत्येव स्वीकर्तव्यं, संज्ञाधिकारः न कर्तव्यः। संज्ञाधिकार अभावेपि ऋषिप्रणीतं सूत्रम् अनर्थकं न भवति इति यदा निश्चिनुमः, आनर्थक्यं परिहृतं चेत् इतरथा अर्थवत्वं वर्णयितुं न शक्यते कृत्वा संज्ञासंज्ञिना वा इति परिशेषात् निश्चयते। एवञ्च वृद्धिरादैचित् सूत्रं संज्ञासूत्रमेव। अन्यत्रापि युक्तिः अस्ति, आवर्तिन्यः संज्ञा भवन्ति, वृद्धिशब्दश्च आवर्तते इत्यपि उक्तम्। शुचिवृद्धिः परस्मैपदेषु वृद्धिः अर्ति, उतो वृद्धिर्लुकिहलि अथवा वृद्धिरेचि इत्यादि सूत्रेषु सर्वत्र वृद्धिरेचि इति तु अन्यादेशः वृद्धिशब्देन एकादेशविधायकं सूत्रमस्ति। परन्तु अन्यत्र वृद्धिविधायकानि बहूनि सूत्राणि सन्ति। तत्र वृद्धिः भवति चेत् वृद्धिशब्दश्च आवर्तते सर्वत्र। आकार इकार उकाराः न आवर्तन्ते। लघ्वर्थं संज्ञाकरणम् आकार इकार उकारान् उद्दिश्य वृद्धिसंज्ञा विधीयते चेत् वृद्धिशब्दम् आवर्त्य सर्वथा व्यवहारः क्रियते। तेन संज्ञानां प्रत्यायनं भवति, संज्ञाः प्रत्यायन्ते। अतः अनावृत्त यदि यश्च आवर्तते स संज्ञे, पूर्वोच्चारितः संज्ञे इति पक्षः गतः। एवञ्च आवर्तिन्यः संज्ञा वर्तति, आदेशशब्दः न आवर्तते, अतः आदेशशब्दः संज्ञाबोधको न भवति। वृद्धिशब्द एव आवर्तते, वृद्धिशब्द एव संज्ञाबोधको भवति इत्यपि अस्माभिः ज्ञातुं शक्यते इति कृत्वा संज्ञासंज्ञसन्देहः तर्हि सिद्धः। एवञ्च संज्ञाधिकारः न कर्तव्यः इत्येवं तत्र समाधानं लब्धं भवति। एवं अन्यः अपि विचारः बुद्ध्यादिचित्र किमर्थं शास्त्रम् इति चेत् अन्योन्याश्रयदोषपरिहारार्थं शास्त्रं निवर्तकत्वात् सिद्धम् इत्युक्तं किल। अस्तु, इदानीम् अत्र विचारान्तरे प्रत्यवयवं वाक्यपरसमाप्तिः समुदाये वाक्यपरसमाप्तिः इति तु इतः उद्धृत्य पूर्वमेव मया उपपादितं। प्रत्येकं आकार इकार उकाराणां प्रत्येकं संज्ञा वा समुदितानां संज्ञा वा इति विचारः अत्र प्रस्तुतः, तदपि पूर्वमेव प्रतिपादितमस्ति। लोके दृष्टान्तद्वयमस्ति, दृष्टान्तं स्वीकृत्य वयमपि निर्णयं कर्तुं प्रभवामः। यत्र सहग्रहणं न भवति करोति, अन्यत्रापि सहग्रहणं विनापि समुदायसंज्ञा सिद्ध्यति, अत्रापि प्रत्येकं ग्रहणं विनापि प्रत्येकं संज्ञा सिद्ध्यति इति कृत्वा प्रत्येकं ग्रहणं कर्तव्यम् इति शङ्कापि निराकृता।
एवम् अत्र अवशिष्टम् अवशिष्टः विषयः कः भवति चेत् वृद्धिरादैच् इत्यत्र मध्ये तकारः श्रूयते। अयं तकारः आकारस्य तपरकरणार्थं कृतं वा ऐच्यस्य तपरकरणार्थं कृतं वा? तपरसूत्रं तपरस्तत्कालस्य इति सूत्रमस्ति। आकारः तपरः इति वर्तते। तपरसूत्रे तः परो यस्मात् सः तपरः तादपि परस्तपरः इति विग्रहद्वयमपि स्वीकृतम्। एवञ्च तः परः यस्मात् सः तपरः इत्युक्ते आकारः तकार परकः। एवम् आकारस्य तपरकरणं कृतम्। आकारस्य तपरकरणं किमर्थम् इति चेत् सवर्णग्रहणार्थम्। अत्र प्रसङ्गात् गुणाः भेदकाः वा गुणाः अभेदकाः वा इति वा विचारः प्रस्तुतः। उच्यतान् उदात्तत्वानुदात्तत्वादीनां गुणानां भेदकत्वमस्ति वा अभेदकत्वमस्ति वा? गुणाः भेदकाः इति कश्चन पक्षः, अभेदकाः गुणाः इति अन्यः पक्षः। भेदकत्वात् गुणस्य इति स्वीकृत्य आकारकस्य तपरकरणं कर्तव्यम् इति प्रश्नः कृतः। अतः आकारः तपरः क्रियते चेत् तर्हि सवर्णानां ग्रहणं भवति। तपरकरणं किमर्थम्? आकारस्य तपरकरणं सवर्णार्थं। सवर्णानार्थम् इत्युक्ते कः अर्थः? अनुदितसूत्रेणैव सवर्णग्रहणं भवति चेत् तपरकरणं किमर्थम् इति चेत् तपरस्तत्कालस्य इति सूत्रेण सवर्णानां ग्रहणं विधीयते वा तत्कालानामेव ग्रहणं क्रियते इति नियमः स्वीक्रियते वा इति विचारः करणीयः। अनुदितसूत्रेण यत् सवर्णग्रहणं प्राप्तं तस्य सवर्णग्रहणम् इदानीं नियम्यते। सवर्णानां तत्कालानामेव सवर्णानां ग्राहकं भवति। ह्रस्वस्य त्रिमात्रचतुर्मात्राणां वा आदेशानां ग्रहणं मा भूत् इत्येतदर्थम् एतत् स्वीक्रियते इति। एवञ्च आकारः तपरकरणः कृतश्चेत् दीर्घः आकारः वृद्धिसंज्ञको भवति। त्रिमात्रिकः आकारः चतुर्मात्रकः आकारः वृद्धिसंज्ञको न भवति इति उक्तं भवति। एवञ्च तत्र अभेदकत्वपक्षाश्रयणेनैव इदं सिद्ध्यति। अभेदकाः गुणाः इति पक्षः स्वीक्रियते। तत्र उपपादनमपि अस्ति। अस्ति दधिसख्यक्षणाम् अनमुदात्तः इति सूत्रे उदात्तग्रहणं करोति पाणिनिः। अनङ्गमुदात्तम् उच्चार्य अपि इदं गतार्थं भवति। अस्ति दधिसख्यक्षणाम् अनङ् इत्येव अस्तु। अनघः उदात्तत्वेन उच्चारणं भवतु। आश्रयमाणः गुणः भेदको भवति चेत् तर्हि उदात्तः भवति इति सिद्ध्यत्येव। परन्तु उदात्तग्रहणं किमर्थम् इति चेत् गुणाः अभेदकाः, अतः उदात्तः इति उक्तम् इति। तत्र उदात्तग्रहणेन गुणाः अभेदकाः इति पक्षः सिद्धः इति कृत्वा भेदकत्वात् स्वरस्य इति तु इदानीं नाश्रयणीयम्। एवञ्च अत्र किम् आश्रयमाणः गुणः भेदको भवति। एवञ्च भेदकत्वात् स्वरस्य तपरकरणं कर्तव्यम् इति प्रतिपादनमस्ति। एवम् असन्देहार्थस्तकारः। तर्हि भेदकत्वं वर्तते चेत् तत्र आश्रयमाणः गुणः भेदकः भवति, सवर्णग्रहणं भवति इति उक्ते। एवमपि असन्देहार्थस्तकारः इति तकारः असन्देहार्थम् ऐच् इत्यत्र तकार उच्चारणं नास्ति चेत् वृद्धिसन्धिः भवेत्। सन्धिः आकारः तत्र वर्तते वा न वा इति सन्देहः लब्धावकाशः भवति। एवम् उत्तरत्रापि तादपि परस्तपरः इति व्याख्यानं स्वीकुर्मश्चेत् तत्र ऐचः अपि तपरत्वं भवति। एवञ्च ऐकार औकारयोरपि दीर्घयोरेव ग्रहणं, न तु त्रिमात्रचतुर्मात्राणां स्थानिनां त्रिमात्रचतुर्मात्राणाम् आदेशाः न भवन्ति। त्रिमात्रचतुर्मात्राः आदेशाः न भवेयुः इत्येतदर्थं तपरकरणम्। अत्र उदाहरणः खट्वा ऐतिकायनः। खट्वा शब्दे आकारः दीर्घः द्विमात्रिकः। ऐतिकायनः इत्यत्र ऐकारोपि द्विमात्रिकः। आहत्य चतुर्मात्रा स्थानिकत्वमस्ति। एवञ्च तस्य आदेशभूतः ऐकारोपि चतुर्मात्रिकः भवेत् इति प्रश्नः भवेत्। एवं खट्वा औपगवः इत्यादौ गङ्गा ओघः इत्यादौ त्रिमात्रः भवेत्। गङ्गाशब्दे आकारः द्विमात्रिकः, ओघशब्देपि द्विमात्रिकः। एवं द्विमात्र गङ्गा उदकम् इत्यत्र त्रिमात्रिकः भवेत्, गङ्गा ओघः इत्यत्र चतुर्मात्रो भवेत् इत्येवं प्रश्नाः भवन्ति चेत् सर्वत्र आदेशः द्विमात्रक एव भवति इत्येतदर्थम् ऐचः अपि तपरकरणम् आवश्यकं। तादपि परः तपरः इत्येवं व्याख्याने स्वीकृत्य तपरकरणं भवति। ऐचपि द्विमात्रिक एव भवति इति। एवं तर्हि रुदोरप् इत्यादौ रुदोरप् इत्यत्र तपरस्तत्कालस्य इति वर्तते। क्रियमाणेऽपि तपरकरणे
कस्मादेव त्रिमात्रचतुर्मात्राणां स्थानिनां त्रिमात्रचतुर्मात्रा आदेशाः न भवन्ति इति प्रश्ने कृते तपरस्तत्कालस्य इति नियमात् इति समाधानम् उक्तम्। एवञ्च तपरसूत्रं नियमार्थं सवर्णग्रहणार्थ तत्कालानां ग्रहणार्थविचार तत्कालानामेव ग्रहणं यथा स्यात् अन्यत्र मा भूत् इत्येतदर्थं नियमार्थम् इदं सूत्रम् इति तपरस्तत्कालस्य इति नियमार्थम् इत्युक्तम्। तर्हि तः परो यस्मात् सः तपरः यदि अन्यत्र अयमेव दोषः तत्रैव समाप्तिः भवति। रुदो रप् इति सूत्रमस्ति। रुदो रप् इत्यत्र तत्र तपरकरः इत्युक्ते ह्रस्वान्तधातवः केचन अस्ति, दीर्घान्तधातवः केचन सन्ति। यथा स्तु स्तुतौ यु मिश्रणे धातुद्वयं ह्रस्वान्त, एवं लूय् छेदने पूयि पवने इत्यत्र दीर्घान्तधातु। रुदोरप् इत्यत्र यदि ह्रस्वान्तधातुभ्यः अप्रत्ययः सिद्ध्यति तपरकरणे क्रियमाणे तादपि परः इत्युक्ते उकारः तपरः ह्रस्वः भवेत्। एवञ्च ह्रस्वात् धातुसङ्ग्राहकः भवति। यवः स्तवः इत्यत्र अप्रत्ययः सिद्ध्यति। लवः स्तवः इत्यत्र लवः पवः इत्यत्र दीर्घान्तधातुभ्यः अप्रत्ययो न भवेत् तपरकरणे कृते इति दोषः अस्ति। रुदोरप् इत्यत्र तकारात् परः उकारः गृहीतः इति चेत् ह्रस्व उकारान्तात् धातोरेव अप्रत्ययः भवेत्। दीर्घ उकारान्तधातुभ्यः अप्रत्ययः न भवेत्। एवञ्च लूय् छेदने इति धातोः पूयि पवने इत्यस्मात् धातोश्च अप्रत्ययो न भवेत् इति दोषणं प्रतिपादितं। तर्हि समाधानमुक्तं तत्र अयं तकारः न भवति दकारः इति। रुदोरप् इत्यत्र तत्र तपरकरणं न प्रसक्तं। रुदोरप् इत्यत्र रुद् इति दकारः तत्र उच्चार्यते, नेदं तपरकरणम् इति समाधानम् उक्तं। तर्हि दकारस्य किं प्रयोजनं? तपरकरणस्य तु प्रयोजनमस्ति तत्कालग्रहणं। दकारस्य किं प्रयोजनं चेत् भाष्यकाराः प्रौढ्या वदन्ति अथ किं तकारे यत् किञ्चित् असन्देहार्थस्तकारः तकारोऽपि अथ मुखसुखार्थस्तकारः दकारोऽपि। एवं तकारे यत् प्रयोजनमस्ति तदेव दकारस्यापि प्रयोजनं भवितुम् अर्हति। ऋते तपरकरणं तपरस्तत्कालस्य इति सूत्रप्रवृत्तिर्मास्तु मास्तु इत्येवं समाधानम् उक्त्वा रुदोरप् इत्यत्रापि लक्ष्यसाधनं कृतं। एतावता सूत्रभाष्यं समापितमस्ति। अतः वृद्धिरादेशसूत्रे इमे विषयाः पदच्छेदविषये मतद्वयं द्विपदं सूत्रं त्रिपदं सूत्रम् इति। अतः अन्ते चोःकुः इति कुत्वं करणीयं वा न वा कुत्वस्य प्राप्तिरस्ति वा न वा इति प्रश्ने कृते भसौज्ञाश्रयणात् समाधानम् उक्तं। तद्भावितानां ग्रहणं वा आदेशमात्रस्य ग्रहणं वा इति विचारे कृते आदेशमात्रस्यैव ग्रहणम् इति सिद्धान्तः। तद्भावितपक्षे शालीयः मालीयः इत्यादि दोषं अवशिष्टं भवति इति समाधानम् उक्तं। प्रत्येकं वाक्यपरिसमाप्तिः समुदाये वाक्यपरिसमाप्तिः इति द्वैतं भवति। तथापि लोकदृष्टान्ताश्रयणेन अत्र प्रत्येकग्रहण अभावेपि प्रत्येकमेव संज्ञा क्रियते। देवदत्त यज्ञदत्त विष्णुमित्रा भोज्यन्ताम् इति वत् इति समाधानम् उक्तम्। अनन्तरम् अन्योन्याश्रयदोषस्तु सिद्धन्तु नित्यशब्दत्वादित्यनेनैव परिहृतम्। एवञ्च तपरकरणस्यापि प्रयोजनं तपरसत्कालस्य इति सूत्रस्य नियमार्थत्वं स्वीकृत्य वारितम्। इत्येवं संग्रहेण वृद्धिरादिसूत्रं स्वीकृत्य यथाभाष्यं तस्य विचारः प्रस्तुतः। विद्वांसः प्रमाणं विदुषां सन्निधाने इदं वक्तुम् अवकाशः लब्धः इति कृत्वा आनन्दम् अनुभवामि। श्रीचरणानां परमज्येष्ठमहासन्निधानं श्रीचरणानां नाम्ना स्वातिवाक्यार्थसभा प्रचलति इति कृत्वा तेषाम् अनुग्रहः सर्वथा अपेक्ष्यते। शृङ्गेरी शारदापीठाधीश्वराणां जगद्गुरुचरणानां चरणविन्दयोः साष्टाङ्गं प्रणिपत्य एतावता अहं वाक्यार्थं समापयामि। कृतज्ञताश्च निवेदयामि। आचार्येषु धन्यवादान् व्याहरामि। एवं तेषाम् अनवद्यः यः शास्त्रप्रवाहः सः अस्माभिः बहुधा सभासु साक्षात्कृतः वर्तते। इदानीं पुनरेकवारम् अयं प्रवाहः साक्षात्कृतः। अस्मिन् वयसि एतादृशं शास्त्रस्मरणम् अस्मासु भवति वा इति तु न विद्मः न विजानीमः। ते सर्वाण्यपि शास्त्राणि एवं रीत्या स्मरन्ति। तेषु प्रणामान् समर्पयामि। वृद्धिरादेशि सूत्रम् अधिकृत्य अयं वाक्यार्थविचारः इतः परं सर्वासुपि सभासु माङ्गलिकः स्यात् इत्यपि आशां स्थापयामि मनसि। एवम् इदानीं छात्राणां वाक्यार्थाः सन्ति। यथासम्भवम् आचार्याणाम् उपस्थितिं कामयामः। यथासम्भवम् अवश्यं कामयामः। अवश्यं शृणुमः।
दर्पणमिति व्याख्या तत्रापि तदपि अत्र वर्तमाने परोक्षेष्वो भाविन्यर्थो भविष्यति इति अत्र कारकार्थम् अत्र वर्तमाने इत्यंशेन घटः शक्तिः कुत्र इत्युक्ते वर्तमाने घटः घटलकारस्य वर्तमाने इदानीम् अर्थः कालः तावत् आख्यातार्थविशेषः भूमिका इदानीं पूर्वस्मिन् धात्वर्थनिर्णये तावत् फलव्यापारयोः धातुषु आश्रयनिधिस्मृताः इत्यनेन आख्यातसामान्यर्थः तु प्रतिपादितः इदानीं सामान्यार्थविषयकज्ञानानन्तरं विशेषार्थविषयकजिज्ञासया तावत् कालविशेषरूपस्य अर्थस्य तावत् इदानीं कालविशेषरूपार्थस्य निरूपणस्य तावत् अवसरः आगतः इति कारणात् अवसरसङ्गत्या इदानीं कालविशेषार्थः नाम वर्तमानादयः इदानीम् अत्र निरूप्यते तर्हि इदानीं वर्तमाने इति अत्र अस्ति तर्हि वर्तमाने अर्थे धातुः लट्लकारः भवति इदानीम् अत्र प्रश्नः भवति क्रियमाणे अंशे एव शक्तिः वक्तव्यः लोके तावत् दिवादीनामेव श्रवणमस्ति न तु लडादीनां श्रवणं तावत् लोके नास्ति तर्हि वर्तमाने लट् इति कथं वक्तुं शक्यते इति शङ्कायाम् अत्र पक्षद्वयं वर्तते आदेशानां वाचकत्वं स्थानिनां वाचकत्वम् इति अत्र लोके यद्यपि दिवादीनामेव श्रवणं वर्तते दिवादीनामेव अत्र वर्तमानद्वारः अर्थः भवन्ति ते अर्थाः अत्र स्थानिनि लडालो आरोप्य वर्तमाने लट् इति पाणिनिना कृतम् अत्र कथं किमर्थम् आरम्भः इत्युक्ते अत्र लाघवार्थम् इत्युक्ते अत्र प्रत्येकस्मिन् अष्टादशप्रत्यये तावत् वर्तमाने इत्युक्ते वर्तमाने दस् वर्तमाने इत्युक्ते वर्तमाने दस् वर्तमाने चि इति प्रत्येकस्मिन्नपि प्रत्यये तावत् अर्थरूपस्वीकारे गौरवं वर्तते इति कारणात् एकः स्थानी कल्प्यते स्थानिनि अर्थः अपि नाम आदेशकृते यः अर्थः वर्तते सः तमर्थं स्थानिनि आरोप्य एवं पाणिनिना सूत्रं कृतं वर्तते लाघवार्थं तस्मात् कारणात् यदि लोकप्रयोगानुसारेण पश्यामः तर्हि वर्तमानत्वादयः तावत् दिवादीनामेव अर्थः परन्तु यदि किञ्चित् सूत्रानुसारेण पश्यामः तर्हि तत्र अयं वर्तमानरूपः अर्थः तावत् कालविशेषः लटः एव भवति इति उच्यते तर्हि इदानीम् अत्र तेन वर्तमाने लट् इति वर्तमाने अर्थे धातुः लट् भवति अत्र किं नाम वर्तमानत्वम् इति पृष्टं किं नाम वर्तमानत्वम् इति प्रश्ने दाते अत्र किञ्चित् लक्षणम् उक्तं प्रारब्धाभिसमाप्तत्वं वर्तमानत्वम् इति उच्यते प्रारब्धत्वे सति अप्रसमाप्तत्वं वर्तमानस्य लक्षणम् इति उच्यते इदानीम् अत्र यस्यां क्रियायां प्रारब्धत्वं विद्यते एवमपि अप्रसमाप्तत्वं च यस्यां क्रियायां वर्तते तत्रैव वर्तमानत्वं भवति तत्रैव लट्लकारस्य प्रवृत्तिः तत्रैव भवति इति उच्यते इदानीम् अत्र पाकक्रिया प्रारब्धा सा च क्रिया न परिसमाप्ता तत्रैव प्रारब्धाप्रसमाप्तत्वं वर्तते तत्र लट्लकारः भवति इदानीम् अत्र प्रारब्धत्वं नाम किम् इति अत्र व्याख्यायां किञ्चित् उक्तं वर्तते विनष्टाद्यवैव प्रागभावकत्वं प्रारब्धत्वम् इति उच्यते यः इदानीं क्रिया इत्युक्ते गुणभूतैः अवयवैः समूहः क्रमजन्मनां बुद्ध्या प्रकल्पित अभेदः एव क्रिया इति व्यपदिश्यते इति उक्तं तर्हि अत्र अवान्तरव्यापारः बहवः सन्ति तेषां समूहेन एका क्रिया इति अत्र अनुगमः एका क्रिया तर्हि अत्र यदि क्रियां स्वीकुर्मः तर्हि अत्र आद्यवयवः कश्चन भवेत् अद्यावयवः कश्चन भवेत् मध्ये अवान्तरव्यापारः भवति इदानीम् अत्र यदि पचति इति प्रयोगः तस्मिन् तावत् अधिश्रयणम् इति यः व्यापारः सः आद्यवयवः अधश्रयणम् इत्यः व्यापारः सः अन्त्यावयवः मध्ये बहवः आन्तरव्यापाराः भवन्ति
इदानीमत्र विनष्टाद्यवयो प्रागभावकत्वं प्रारब्धत्वम् इत्युक्ते आद्यवयवस्य यः प्रागभावः सः विनष्टः तादृश विनष्ट प्रागभावविशिष्टः यः आद्यवयः तत्रैव प्रारब्धत्वं वर्तते इत्युच्यते। इदानीमत्र नववादनकालादारभ्य दशवादनकालपर्यन्तं कश्चन पश्यति तर्हि अत्र नववादनकाले तावत् अधिश्रयणं भवति तर्हि तत्र आद्यवयवः वर्तते तस्य प्रागभावः नववादनकालात् यः कालः विद्यते तत्रैव प्रागभावः वर्तते तर्हि तादृश विनष्टप्रागभाव आद्यवयव विनष्टः यः प्रागभावः आद्यवयवस्य तादृश विनष्टप्रागभावविशिष्टत्वम् एव वर्तमानत्वम् इति उच्यते। इदं तत्र पचति इत्यत्र नववादनकाले सः अस्ति। एवम् अपरिसमाप्तत्वं नाम किम् इत्युक्ते अनुत्पन्नध्वंस अन्त्यावयवकत्वम् इत्युच्यते। यः अन्त्यावयवस्य ध्वंसः अनुत्पन्नः नाम इदानीं नववादनकालादारभ्य दशवादनकालपर्यन्तं पचति इत्युक्ते अत्र अन्त्यावयवः तावत् अधश्रयणं तावत् दशवादनकाले भवति तस्य अन्त्यावयवस्य यः ध्वंसः न उत्पन्नः तादृश अनुत्पन्नध्वंस अन्त्यावयवकत्वम् अपरिसमाप्तत्वम् इत्युच्यते। तत् अवयवः अद्यावयवः इदानीं शाखाकर्तनमारभ्यते एवम् अत्र व्यवहारः यदि अधिश्रयणस्य आद्यवयवेन स्वीकरोमि तस्य एवमेव नाम एतावन्तः एतावत् क्रियासमूहः लोकव्यवहारे तत्तु अन्यः अर्थम् इति उच्यते किन्तु शाखाकर्तनं कदाचित् शाखः आरब्धः इति उच्यते शाखाकर्तने आरब्धे तर्हि आद्यवयवेन अत्र अधिश्रयणं स्वीक्रियते एवं स्वीकृत्य विचारः चेत् आद्यवयवः तावत् अधिश्रयणम् इति शाखाकर्तनं तावत् आद्यवयवं स्वीक्रियते आद्यवयवं तर्हि तादृश अनुत्पन्नध्वंस अन्त्यावयवकत्वमपि तत्र वर्तते इति कारणात् इदानीं अनुत्पन्नः यः ध्वंसः अन्त्यावयवस्य यः ध्वंसः अनुत्पन्नः अन्त्यावयवस्य यस्य अनुत्पन्नध्वंसः न उत्पन्नः ध्वंसः यस्य सः अनुत्पन्नः अन्त्यावयवस्य ध्वंसो नोत्पद्यते इदानीं आदिः अन्तः इत्यत्रापि सत्यन्यस्मिन् यस्मात् पूर्वो नास्ति सः आदिः सत्यन्यस्मिन् यस्मात् परो नास्ति सः अन्तः सत्यन्यस्मिन् यस्मात् पूर्वो नास्ति सः आदिः एवं सत्यन्यस्मिन् यस्मात् परो नास्ति सः अन्तः अन्त्यस्य अन्ते भवः अन्त्यः अन्त्यस्य अवयवस्य ध्वंसः यावता नोत्पन्नः तावत् अनुत्पन्नध्वंसक अन्त्यावयवकत्वं यस्य अन्त्यावयवस्य ध्वंसो नोत्पन्नः सः अर्थः। भवद्भिः स्थानिनां वाचकत्वम् आदेशानां वा इति विचारः स्वीकृतः खलु भूषणसाररीत्या उच्यते इति मन्ये एवं स्फोटवादः उक्तः वा स्फोटवादः पठितः वा स्फोटनिरूपणं भूषणसारे स्फोटनिरूपणं पठितं वा न पठितं वा तत्र कारिका अस्ति व्यवस्थितेर्व्यवहृते स्तद्धेतुं न्यायतस्तथा किञ्चाख्यातेन शत्राद्यैर्लडेव स्मार्यते यदि कथं कर्तुरवाच्यत्ववाच्यत्वे तद्विभावय इत्यादि कारिकाः वर्तन्ते भूषणसारे आदेशानां वाचकत्वं स्थानिनां वाचकत्वं वा इति विचारः तत्र बहुलं वर्तते विशेषेण कृतः मनोरमा पठिता वा प्रौढमनोरमा पठिता वा प्रौढमनोरमायाम् आदेशानां वाचकत्वं स्थानिनां वा इत्यादि विचारः निष्फलः कल्पितवाचकत्वस्य उभयत्रापि सत्वात् परमार्थतस्तु स्फोट एव अर्थवान् इति निर्णीतं भट्टोजीदीक्षितैः अतः कल्पितानाम् आदेशानां वाचकत्वं स्थानिनां वा इत्यादि विचारः निष्फलः कुतः कल्पितवाचकत्वं तु उभयत्र अस्ति परमार्थतः वाचकत्वं तु स्फोटस्यैव अन्यत्र नास्ति इति दीक्षिताः समाधन् अस्तु अनन्तरं विवक्षितं वदतु तत्र
प्रारब्धत्वे सति अपरिसमाप्तत्वं वर्तमानत्वम् इति उक्तं तद्वत् अत्र वर्तते इति कारणात् इदानीं पचति इति प्रयोगः। इदानीम् अत्र क्रमेण अत्र दलकृत्यं वर्तते। अत्र लक्षणे तावत् प्रारब्धत्वम् इति एकं दलम् अपरिसमाप्तत्वम् इति दलात्रं वर्तते। प्रारब्धत्वमात्रोक्तौ कुत्र अतिव्याप्तिः इत्युक्ते प्रारब्धत्वमात्रोक्तौ भूतकालादौ एवं भूतकालादौ अतिव्याप्तिः भवति। अतः इत्युक्ते भूतकाले यः प्रारब्धत्वं नाम किम् इत्युक्ते विनष्टाद्यवेव प्रागभावकत्वम् इति उक्तं। तद्वत्तं भूतकालेन नाम ह्यस्तनपाकक्रियायां वर्तते इति कारणात् तत्र अतिव्याप्तिः वर्तते। तर्हि पपाच इत्यस्मिन् स्थाने प्रयोगे पपाचति प्रयोगः कर्तव्यः, परन्तु पचति इति प्रयोगः स्यात्। तद्वारणार्थम् अपरिसमाप्तत्वम् इति उक्तम्। अपरिसमाप्तत्वं तावत् अनुत्पन्नध्वंस अन्त्यावयवकत्वं। तद्वत्तं तावत् अत्र नास्ति। कुतः इत्युक्ते यः अन्त्यावयवः यस्तनपाकस्य सः तु ध्वस्तः इति कारणात् तत्र तावत् वर्तमानत्वस्य प्रतियोजनं भवति इति कारणात् किं क्रियते तादृशस्थले तावत् अतिव्याप्तिः वर्तते। इदानीं केवलम् अपरिसमाप्तत्वमात्रोक्तौ भविष्यत्कालादौ अतिव्याप्तिः भवति। भवद्भिः परिष्कृतम् अनुत्पन्नध्वंसावयवकत्वं कस्य तादृश अवयवविशिष्टः कः? अनुत्पन्नध्वंस अवयवी कः? अवयवी पदार्थः कः? अवयवाः अन्त्यावयवः न ध्वस्तः सत्यम्। अवयवी कः? इदानीं वर्तमानत्वं भूतत्वम् इत्यादिकं कुत्र विद्यते? अत एव क्रियायाः अन्यपदार्थत्वम्। एवञ्च यस्याः क्रियायाः अन्तिमः अवयवः न ध्वस्तः इत्येवं खलु वर्णनीयम्। एवञ्च तादृश क्रियाबोधकः कः? पाकक्रियाबोधकः कः? धातुः भवति खलु। धातुः भवति। लट् प्रत्ययः धातोः विहितः। एवञ्च अत एव वर्तमानक्रियावृत्तेर्धातोर्लट् स्यादित्युक्तम्। वृत्तित्वञ्च वाचकतासम्बन्धेन। एवञ्च वर्तमाना या क्रिया तादृशक्रियायाः वाचकः यो धातुः तादृशधातोः द्योतकतया लट्प्रयोगः क्रियते। क्रियावृत्तिः धातुः कथं भवति? वर्तमानक्रियावृत्तिः इत्युक्ते वर्तमानकालिकक्रियाबोधकः धातुः। एवञ्च कालबोधकत्वं धातोर्वा प्रत्ययस्य वा? वर्तमानकालबोधकत्वं धातोः वा प्रत्ययस्य वा? तत्रापि पक्षद्वयं वर्तते। वाच्याय वर्तमानत्वादः अथवा द्योत्यार्थः इति अत्र पक्षद्वयं वर्तते। एवं सम्यक् अस्ति। यथा प्रातिपदिकार्थः पञ्चकं भवति तथा धात्वर्थः अपि पञ्चकं भवति इति पक्षः। इदानीं केवलम् अपरिसमाप्तत्वमात्रोक्तौ तावत् भविष्यत्कालादौ अतिव्याप्तिः वर्तते इति कारणात् तद्वारणार्थं प्रारब्धत्वम् इति धर्मं निवेशितं वर्तते लक्षणे। इदानीम् अत्र किमुच्यते? अत्र किञ्चित् दर्पणव्याख्यायाम् एवम् अस्ति। ननु इदानीं किम् उक्तं मूलकारैः इत्युक्ते प्रारब्धत्वम् अपरिसमाप्तत्वम् इति एतद्वयं यस्यां क्रियायां वर्तते तत्र वर्तमानत्वं वर्तते इति उक्तम्। इदानीं तु वर्तमानत्वं नाम कश्चन कालविशेषः। इदानीं वर्तमानत्वं नाम किम् इत्युक्ते क्रियायां यद् वर्तते तद् वर्तमानत्वम् इति कथं वक्तुं शक्यते? इदानीं किम् अत्र मधुरत्वं नाम किम् इत्युक्ते मधुरत्वं वर्तते इति कथं वक्तुं शक्यते? मधुरत्वम् इति किञ्चित् अन्यदेव वक्तव्यं, परन्तु क्रियायां यद् वर्तते तदेव वर्तमानत्वम् इति कथं वक्तुं शक्यते? तस्मात् इदानीम् अत्र प्रारब्धत्वम् अपरिसमाप्तत्वम् इति एतद्वयं क्रियाविशेषं क्रियायामेव कालः तदेव तत् समानार्थेन उच्यते। कालसामान्यस्य बोधस्तु क्रियां विना वक्तुं शक्यते, परन्तु कालविशेषादीनां बोधः नाम वर्तमानकालीनां बोधः तावत् क्रियाम् आधारीकृत्य एव वक्तव्यम् इति कारणात् प्रारब्धत्वम् अपरिसमाप्तत्वम् इति एतद्वयं यस्यां क्रियायां वर्तते तत्र वर्तमानत्वं वर्तते इति क्रियाम् आधारीकृत्य एव कालविशेषस्य बोधः भवति। कालसामान्यस्तु बोधः क्रियां विना उपपादयितुं शक्यते, परन्तु कालविशेषस्य बोधः तावत् क्रियाम् आधारीकृत्य वक्तव्यम्। प्रश्नः तावत् अयमेव, कथम् अत्र क्रियायां यत् वर्तते तदेव कालः इत्युच्यते? अत्र निरुक्तभाष्यकारैः किम् उक्तम् इत्युक्ते किं भावकालकारकसङ्ख्याः तिङर्थाः इति उच्यते। तिङर्थः इत्युक्ते अत्र प्रत्यग्रहणे तदन्ताः अर्थाः तिङन्तानाम् एते अर्थाः भवन्ति। तर्हि भावकालकारकसङ्ख्याः इति उक्तं। तर्हि भावः नाम भावः इत्यनेन व्यापारः क्रिया स्वीक्रियते।
तर्हि क्रियान्यः क्रियान्यः भवति कालः अन्यः भवति तर्हि क्रियायां कालः वर्तते अन्यः भवति तर्हि क्रियायां यद् वर्तते तदेव वर्तमानत्वम् इति उक्तं तत् कथं वर्तमानत्वं नाम अन्यत् किञ्चित् तदेव एव अत्र वस्तुतः इत्यनेन वस्तुतस्तु इत्यनेन दण्डमुहूर्ताद्यात्मकः कालस्य धर्मः वर्तमानस्य कर्तव्यमिति वा अत्र दण्डमुहूर्तादयः खण्डकालः एव अत्र स्वीकर्तव्यः क्रियायां यत् प्रारब्धत्वं वर्तते अपि समाप्तिः वर्तते तन्न स्वीकर्तव्यम् इति अत्र व्याख्यानं क्रियायाः कालत्वं कथं भवति? क्रियाभेदाय कालस्तु इति पूर्वं क्रियाभेदाय कालस्तु संख्या सर्वस्य भेदिका इति वचनमस्ति खलु। क्रियाभेदकः कालः भवति। क्रियाभेदाय कालस्तु संख्या सर्वस्य भेदिका अतः कालः क्रियायाः भेदकः भवति। तस्मात् किं कर्तव्यम् इत्युक्ते प्रारब्धत्वम् अप्यसमाप्तत्वं एतद्वयं क्रियायां यदि स्यात् तदानीमेव वर्तमानत्वं भवति इति तदपेक्षया वस्तुतस्तु दण्डमुहूर्ताद्यात्मकः खण्डकालः एव वर्तमानत्वमिति वाच्यः इत्युच्यते। तत्र खण्डकालः इदानीं नववादनकालादारभ्य दशवादनकालपर्यन्तं कश्चन पश्यति इत्युक्ते मध्ये बहवः खण्डकालाः सन्ति तत्रैव वर्तमानत्वं वर्तते इति स्वीकर्तव्यं तर्हि तत्र किं कर्तव्यम् इत्युक्ते तर्हि वर्तमानत्वं नाम किम् इति पुनः प्रश्नः भवति। वर्तमानत्वं नाम शब्दप्रयोग अधिकरणत्वं वर्तमानत्वम् इति उच्यते। यस्मिन् काले तावत् अयं पचति इति शब्दस्य प्रयोगः पचति इति शब्दप्रयोगः क्रियते तादृश शब्दप्रयोग अधिकरणः यः कालः तस्मिन्नेव काले वर्तमानत्वम् अधिकरणं यः कालः तस्मिन्नेव काले वर्तमानत्वं भवति इति कियत्पर्यन्तं गोष्ठी चलति भोः वासुदेव? कियत्पर्यन्तं कालः कियान् अस्ति? सायङ्कालपर्यन्तम् अस्ति आचार्याणां यथासम्भवमेव स्थितिः चिन्ता नास्ति। यथासम्भवम् इदानीम् एतद् वाक्यार्थश्रवणानन्तरम् अहं तर्हि इदानीं वर्तमानत्वं नाम किम् इत्युक्ते शब्दप्रयोग अधिकरणत्वं वर्तमानत्वम् इति उच्यते। इदानीं नववादने कश्चन पचति इति प्रयोगं पचति इति प्रयुङ्क्ते तदानीं तावत् तादृश पचति इति शब्दप्रयोग अधिकरणं यः कालः तस्मिन्नेव वर्तमानत्वं भवति इदमेव वर्तमानत्वम् इति उच्यते। इदानीं पुनः शङ्का भवति भोः अयं तावत् नववादनकालादारभ्य दशवादनकालपर्यन्तम् अयं पचति परन्तु भवता किम् उच्यते वर्तमानत्वं नाम किम् इत्युक्ते शब्दप्रयोगादिकरणत्वं वर्तमानत्वम् इति उच्यते तच्च तस्मिन्नेव वर्तमानत्वं वर्तते यदि उच्येत तर्हि केवलं नववादनरूपे खण्डकाले एव वर्तमानत्वं भवति तर्हि एवं तत्रैव पचति इति प्रयोगः परन्तु अयं तावत् नववादनादारभ्य दशवादनपर्यन्तं पचनस्ति तर्हि तादृशस्थले कथं व्यवहारः इत्युक्ते तदानीम् उच्यते तदादिन्यायेन स्वीकुर्मः अयं तदादिन्यायेन अयम् तदादिन्यायेन नाम खण्डकालानां ग्रहणं कर्तुं शक्यते। इदानीं पुनः अत्र शङ्का भवति इदानीं अयमेव आदिव्यापारः तावत् अत्र नववादनकाले भवति। इदानीम् अयं पचति इति प्रयोगं करोति पचति इत्यत्र शब्दप्रयोग अधिकरणं यः कालः वर्तते स एव आदिकालः इति स्वीकुर्मः इतरेषां तावत् समूहेन स्वीकारे भवितुम् तदान्यायेन एवं स्वीकुर्मः इति अस्य समाधानम् उक्तम्। उपरि प्रश्नः क्रियते भो इदानीं तावत् कथं तदादिन्यायेन इतरेषां ग्रहणं कर्तुं शक्यते। इदानीं क्रिया इत्युक्ते अत्र मध्ये तावत् अवान्तरव्यापारः बहवः सन्ति तद् मिलित्वा अनुगमः भवति एका क्रिया इति भवति तद्वत् तत्र न भवितुम् अर्हति किल। कुतः इत्युक्ते एकनिमेषादिकनववादनकालापेक्षया द्विनिमेषादिकनववादनकालः अन्यः एव वर्तते इति कारणात् तदादिन्यायेन इतरेषां ग्रहणं न कर्तुं शक्यते। तर्हि यदि एवं स्यात् तर्हि पूर्वोक्तदोषस्य दोषस्य तादृश्यमेव वर्तते तर्हि एवं नववादने एव पचति इति प्रयोगः स्यात् परन्तु अयं तावत् नववादनकालादपि दशवादनपर्यन्तं कथं सङ्गच्छते इत्युक्ते अत्र किञ्चित् परिष्कारः क्रियते। कः परिष्कारः इत्युक्ते शब्दप्रयोग अधिकरणकृति कालत्वव्याप्य धर्मत्वेन उपलक्षित तत्तत्कालत्वावच्छिन्ने घटः स्थितिः भवति। यद्यपि शब्दप्रयोग अधिकरणं यः कालः सः तावत् केवलं नववादने वर्तते तस्मिन्नेव काले शब्दप्रयोग
वृत्ति कालत्वं नाम तस्मिन् अधिकरणं भवति कालः तस्मिन् अधिकरणे कालत्वं वर्तते तादृशकालत्वेन उपलक्षितः इतरकालत्वानि उपलक्षितानि इतरकालत्वानि इति एकनिमेषाधिकनवादनकालेपि कालत्वं वर्तते तद्वत् शब्दप्रयोग अधिकरणवृत्ति कालत्व व्याप्य धर्मत्वेन उपलक्षिते तत्तत् कालत्वावच्छिन्ने व्याप्यधर्मः कः अत्र एकनिमेष नाम शब्द पचति इति यः प्रयुज्यते तस्मिन् तस्य प्रयोग अधिकरणं भवति अधिकरणं यः कालः तस्मिन् काले कालत्वं तदेव व्यापकः धर्मः भवति इतराणि कालत्वानि तावत् व्याप्यः धर्मः धर्मः कालत्वानि कालत्वादयः एतेषां व्याप्यत्वम् एवं तत्रापि कालत्वं वर्तते तेषां ग्रहणं तावत् उपलक्षणमित्येव तेषां ग्रहणं भवति यद्येवं स्यात् तर्हि अत्र नववादनादारभ्य दशवादनपर्यन्तं सः पचति तदानीम् अत्र पूर्वोक्तदोषः न भवति उपलक्षणविधया इतरेषां ग्रहणं कर्तुं शक्यते इति कारणात् एवं समाधानं वर्तते अत्र अत्र एवं वर्तमानरूपः यः अर्थः सः लकारस्य वाच्यर्थो उत द्योत्यार्थो वा इति प्रश्नः अत्र पक्षद्वयं वर्तते लकारादि पक्षद्वयं वर्तते अत्र लकारादयः वर्तमानत्वादि वाच्यः वर्तमानत्वेन वाच्यः एव द्योत्यः इति एकः पक्षः वाच्यादि एकः पक्षः द्योत्यः इति पक्षस्य प्रारम्भे बीजं किम् इत्युक्ते अत्र यदि कालस्य उपवादनं कर्तव्यं तर्हि क्रियामाधारितरीत्या वक्तुं शक्यते इति उक्तम् यदि केवलं धातोः व्यापारमात्रम् अर्थः किं भो क्रिया तावत् कालं न तिष्ठति तर्हि कथं केवलं व्यापारस्य केवलं धातोः केवलं व्यापारोत्थानार्थः परन्तु कालसामान्यनिष्ठव्यापारवाचकत्वं धातोः वर्तते इति उक्तम् तर्हि अत्र कालसामान्यनिष्ठव्यापारवाचकत्वं धातोः वर्तते तर्हि कालविशेषनिष्ठव्यापारवाचकत्वं धातोः अत्र कालविशेषस्य द्योतकं भवति लकारादयः इति उक्तं तेन लकारादीनां द्योतकत्वं वर्तमानस्य रूपः अर्थः लकारेण द्योत्यते तत्समुद्व्याहारे तावत् वर्तमानस्य रूपः अर्थः तावत् लकारेण द्योत्यते अत्र धात्वर्थः कः इत्युक्ते काल एवं लकारार्थः धात्वर्थः कः इत्युक्ते कालविशेषनिष्ठव्यापारवाचकः भवति व्यापारः धातुना विधीयते तत्र कालविशेषरूपः एव वर्तमानत्वादयः सः तु लट्समुद्व्याहारेण लट्लकारेण द्योत्यते इति उच्यते अयमेकः पक्षः अपरः पक्षः वाचकः एवम् अत्र वर्तमानत्वादयः धातुना न विद्यते परन्तु लकारेणैव उच्यते लकारवाच्याः एव वर्तमानत्वादयः इति उच्यते तत् लकारवाच्यत्वेन कथं तथा स्वीकारे किं नीतम् इत्युक्ते अत्र अन्ये व्यतिरेकाभ्याम् एवं शक्तिः विद्यते यत्र लकारस्य श्रवणं वर्तते तत्रैव कालविशेषस्यापि बोधः भवति यत्र लकाराणां लडादीनां श्रवणं नास्ति तत्र कालविशेषस्य बोधः एव भवति इति कारणात् अन्ये व्यतिरेकाभ्याम् अयं वर्तमानत्वादयः लडादिवाच्यः एव द्योत्यः अस्य उपरि एकैव लडभावे वर्तमानता बोधः वर्तमानस्य बोधः केवलं शब्देन वर्तमानकालः वर्तमानकालः इति शब्देन वर्तमानकालः परन्तु पचति इत्येव शब्दः तेन वर्तमानत्वं अपि लडर्थः उच्यते स्थाने प्रयुक्तम् पततु किं वदन्ति महेश्वरशास्त्रिनः किं वदन्ति वर्तमानकालः इति शब्देन वर्तमानकालः अवबुध्यते इति कालप्रत्ययाभावः कालप्रतीतिः प्रयोगाभावे नास्ति
लट् प्रयोगे सति कालप्रत्ययः जायते इति च शक्तिग्राहकतया लोट् प्रत्यये इदं नास्ति किल काललोपः न जायते इति उच्चारणे ज्ञातम् सम्यक् न वर्तमानकालः श्रूयते। वर्तमानकालः उच्यते सम्यक् न श्रूयते। किमस्ति? इदानीं श्रूयते वा आचार्य? इदानीं श्रूयते। वदतु, श्रूयते। तत्र लकारप्रयोगाभावे कालबोधो न जायते इति लकारप्रयोगे च कालबोधो जायते इति अन्वयव्यतिरेकेण शक्तिग्रहो भवति इति उक्तम्। वर्तमानकालः इति शब्देन वर्तमानकालबोधो जायते लट् प्रयोगं विनापि इति अथवा लोट् लकारप्रयोगे सति पचति इत्यत्र न, क्रियागतं वर्तमानत्वं कथं बोध्यते? वर्तमानकालः इत्युक्ते वर्तमानकालत्वेन रूपेण वर्तमानकालः बोध्यते, परन्तु क्रियागतं वर्तमानत्वं कथं बोध्यते? धातुसमव्याहृतलकारेण खलु। यदा अस्य वर्तमानत्वं नाम व्यक्तिगतं वर्तमानत्वं, व्यक्तिनिष्ठं वर्तमानत्वं वा घटनिष्ठं वर्तमानत्वं वा क्रियानिष्ठं वा कथं बोध्यते? वर्तमानकालः इत्युक्ते घटनिष्ठः वर्तमानकालः भवतु। यत् आश्रयबोधनः कथं भवति? क्रियानिष्ठं वर्तमानत्वं केन बोध्यते? अत्र यदि लकारादीनां कालविशेषवाचकत्वं स्वीक्रियते तर्हि अत्र तक्रकौण्डिन्यन्यायेन तावत् अत्र बाध्यबाधकभावः वर्तते किल इति। कथं बाध्यबाधकभावः इत्युक्ते इदानीं यदि सावकाशस्थलेपि सामान्यविधिः बाधः भवति विशेषरूपेण तत्र इदानीं लक्कर्मिणिजभावे च आकर्मकेभ्यः इति सूत्रेण कर्तरि अत्र लडादयः भवति लः भवति इति उक्तं। लः इत्यनेन दशलकाराणां ग्रहणम् उक्तं वर्तते। अत्र अयं सामान्यशास्त्रं भवति। तर्हि अत्र वर्तमाने लट् इति केवलम् अयं वर्तमानकालः लट्लकारस्य वाच्यः इति उक्तं। तर्हि विशेषविधिः भवति। तर्हि अत्र इदानीं इदानीम् अत्र उभयोः अपि अवकाशः वर्तते। तथापि अत्र इदं वर्तमाने लट् इति इदं शास्त्रं तावत् विशेषशास्त्रम् इति कारणात् अत्र अनेन बाधः भवति वा सामान्यशास्त्रस्य? यदि बाधः स्यात् तर्हि लः कर्तरिकर्मणि भवति तर्हि कर्तरि लः न भवन्ति किल इत्युक्ते तथा नास्ति। अत्र शक्यतावच्छेदकभेदः भवति। अत्र दशलकारे अत्र कर्तारूपः अर्थः कस्यचित् दशलकार समानः भवति इति कारणात् केवलं लत्वावच्छिन्नेन कर्तृग्रहणं कर्तुं शक्यते। लट्वावच्छिन्नेन अत्र वर्तमानरूपस्य ग्रहणं भवति इति कारणात् शक्यतावच्छेदकभेदः वर्तते इति कारणात् तक्रकौण्डिन्यन्यासे यद्यपि व्याकरणमध्ये स्वीकारः भवति तथापि अत्र बाधो न भवति इति कारणात् लडादीनां वाचकत्वमपि स्वीकर्तुं शक्यते, द्योतकत्वमपि स्वीकर्तुं शक्यते इति पक्षद्वयं कृत्वा सम्यक्। प्रणामान् समर्पयामि। नमस्कारः। वाक्यार्थसभा अत्र प्रवर्तते, अनुवर्तते। एवम्, महान् सन्तोषः।